திருச்சிற்றம்பலம். நம பார்வதி பதயே. ஹர ஹர மகாதேவா. தென்னாடுடைய சிவனே போற்றி. எந்நாட்டவர்க்கும் இறைவா போற்றி. त्रैलोक्य साधनं सुखं सर्वे स्वासीनां दर्भान्तारेमानाः तदेव लक्ष्यं सारे सहाब्दे अस्मिन् वर्तमाने व्यवहारिणे प्रभवादीनां षष्ठी संवत्सराणां इदानीं मंगल विलववर्षनाम संवत्सरे उत्तरायणे चैत्रमासे शुक्लपक्षे सौष्ठम षष्ठाष्टम्यां शुभदिनवासराः बुधनक्षत्रयुक्तायां मंगलवासरसंयुक्तायां नागभूषणी अंबिका महत्सन्निधो अनित्यमानवसंद्रवरात्रिपूजा नवमदिन प्रार्थना उत्तराधरानंदवराजा चित्रादि शिव सुगंधि पूर्णतिराभिषन्मूलाधराभिनन् मूलानक्षराभिरन्नामधेयानां महनक्षत्रे नवरूपन् श्रवणत्रे कीर्तना उत्तरतरे प्रणवी वनसत्रे निदुसन्नतरा सर्विन्नामधेयस्य स्मरन्नाम रूपीनाम्याः उत्तरतरे प्रतिमास्तर प्रकाशनामधेयस्य पुनः मयूरमृगन्
भरणी नक्षत्रादय स्थानत्र सनोजात्र सनुजानाम्नीं कुमारस्वामीनां देस्य भाग्यनाथनाम जिन्नावकरसनामते सुडमानां शिवरत्रनामते सुडमानां शिवराजनामते सुडमानां तववालसिंहनामते सुडमानां गणेन्द्रनामते सुडमानां कंदसामी नामधेयानाम् आवयोः तस्य सककुटुम्बानां क्षेमस्थैर्यवीर्यविजयायिलारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ हान्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थम आदित्यादि नवग्रहदोष परिहारार्थ सिद्ध्यर्थं पुत्र पौत्रहानां पठन पाठन परीक्षा सिद्ध्यर्थं महागणपति वल्ली देवसेना समेत सुब्रह्मण्य प्रसाद लक्ष्मी नारायण प्रसाद फल सिद्ध्यर्थं श्री शिव प्रसादेन दक्षिणामूर्ति अनुग्रह प्रसादेन ज्ञानाभिवृद्ध्यर्थम आदित्यादि नवग्रह दोष परिहारार्थ सिद्ध्यर्थम लक्ष्मी कटाक्ष फल सिद्ध्यर्थम अगत ऐश्वर्यानां प्रार्थना कर्मांगम श्री नागभूषणी अंबिकायाः वसंत नवरात्रि पूजा प्रार्थना कर्मांगत्वेन सर्वारिक्तता सान्ध्यर्थम अस्मिन् संघाभिषेक कर्मकर्तुमाचारमुखेन हम मध्यकारयिष्ये ओम ऐं क्रीं श्रीं अंबिकायाः अभिषेकर्माङ्गत्वेन आचारमुखेन अहं मध्यकारयिष्ये सकलीकृत्योम् असराय नमः शिवाय नमः ईशानाय नमः तत्पुरुषाय नमः होराय सत्योजात विद्यानेत्रं शिवाय नमः हृदयाय नमः सरसे नमः शिखाय नमः कवचाय नमः असराय नमः सत्योटों शिवाय नमः शिवमुख नमः ईशानाय तत्पुरुषाय नमः होराय नमः सत्योजाताय नमः विद्यादेहाय नमः नेत्रेभ्यो नमः शिवाय नमः हृदयाय नमः सरसे नमः शिखाय नमः कवचाय नमः नेत्रेभ्यो नमः असराय नमः ओम ऐं क्रीं श्रीं मामान्यार्घ्योदगेन ईशानाय नमः तत्पुरुषाय नमः घोराय नमः वामदेवाय नमः सत्योजाताय नमः भूजागृद्रव्याणि आत्मानं च प्रोक्ष्य ओम ऐं क्रीं श्रीं महालक्ष्मी नमो नमः शुभं भवतु कल्याणम् आरोग्यं धनसम्पद सर्वशत्रु विनाशाय दीपज्योति नमोऽस्तुते दीपमहालक्ष्मी नमः ओं माताशक्तये नमः ओं अनन्ताय नमः ओं धर्माय नमः ओं ज्ञानाय नमः ओं वैराग्याय नमः ईश्वररत्नस्योपरि ओं गिलां ग्लौं गणपत्यासनाय नमः गणपतिमूर्तये नमः वसुसर्वयुक्ते सौम्य पादारपद्मे तरुणमहात्रं वारणास्यं गणेशम् अभयवरदगस्तं चारुवासाङ्गुसोद्यतचिन्तयेत् विघ्नराजं महागणपते नमः विद्यादेहाय नमः नेत्रेभ्यो नमः ॐ गणानाहं त्वा गणपतिं गवामहे कविं कविनोदनज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नोतिविसीदसादनं महागणपते नमासनं पादयोः पाद्यमर्घ्यमाजमनीयम् स्नानं स्नानानन्तरमाचमनीं परिमलागन्धान् धारयामि गन्धस्वपरिहरित्रा कुङ्कुमार्चनं पुष्पैः पूजयामि भूपतये नमो विनायकाय भुवनपतये नमो विनायकाय भूतानां पतये नमो विनायकाय नमः विघ्नेश्वर महादेव सर्वलोह नमस्कृत मया रत्नम् इदं कर्म निर्विघ्नं गुरु सर्वदा ॐ महागणपतये नमः திருவாக்கும் செய்கிரமம் கைகூடும் செஞ்சல் பெருவாக்கும் வீடும் பெருக்கும் இருவாக்கும் ஆதலால் வானோரும் மானை முகத்தானை காதலால் கூப்பொரு தங்கே வரணாசனான்மா நாகபாசதரங்கிஷ்டம் ரட்டோணதி விக்கிரகம் சசாங்க தௌளம் தியாய தருணம் மகராசம் வருணாயன்மா வித்யாதேகான்மா நேத்ராபியா நமः तत्वायामि ब्रह्मणा वन्दमान सदा शास्ते च मनगणाय प्रमोषीः वरुणाय नमः प्रतेदसे नमः स्वरूपिणे नमः वामपतये नमः ॐ मकरवाहनाय नमः ॐ जलाधिपतये नमः ॐ तीर्थराजाय नमः ॐ पाशकस्थाय नमः हिरण्यशृङ्गाय नमः वसुमाधिपतये नमः वरुणाय नमः सण्डिले नवोतमिताय ईशानाय नमः तत्पुरुषाय नमः घोराय नमः वामदेवाय नमः सत्योजातमञ्च ब्रह्मदेवताभ्यो नमः ॐ भवद्भिः निज्ञातपुण्याहं वाजयिष्ये ॐ वाच्यतामोमावः शिवावस्सन्तु ॐ गन्धाः सुगन्धापान्तों सुमनसः सौमनस्यमस्तोमक्षतम् अक्षतं जारक्षञ्जास्तोमन्वाहार्याः सुमन्वाहार्योस्तों दक्षिणाः सत्यदक्षिणापान्तभगुदेवस्तुडादेवगु मनोरजिज्ञने प्रकस्पदृक्तामदानि सवंसितद्विश्वे देवासूक्तवाच प्रतिभिमाधर्मामागीहिं श्रीमद्मनिष्येमदजनिष्येमदजनिष्येमद्वशमद्वतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्याम्
मनुष्येभ्यस्तम्मा देवावन्द सौभाय विरोमदो मनसमादीयतां समाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्ना स्मः शान्तिः पुष्टिः तुष्टिः वृद्धिः अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनदान समृद्धिस्तु गो ब्राह्मणेभ्य शुभं गोदैसान्यां भगवते सारित्यनमस्तु आग्नेयां यत्पावं तत्प्रतिगितम् उत्तरे कर्मण्य विघ्नम् उत्तरोत्तराभिवृद्धिस्तु सर्वा सम्पदः सन्तु सर्वशोभनमस्तु पुण्याहारो वाक्षतां यत्पुण्यं नक्षत्रं तत्पत्कुर्वितोपविशं यदा वे सूर्यो नक्षत्रसूर्यो कश्चे तत्र जगन्यं पश्येतावत्कुर्यत्कार्यशात् पुण्यायेव कृते पुण्याहं भवन्तो प्रबन्धो पुण्याहं स्वस्ति न इन्द्रो भद्रस्रवाः स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्तार्चर्चनेमिः स्वस्ति नो बृहतमं स्वस्तिं भवनो स्वस्ति हृद्या स्म हवे नमसो वदत्या मित्रं देवं हृदयन्नास्तु अनुराधान् कवृषा वर्धयन्तः सदञ्जीवेम शरदसवीराः हृद्यं भवन्तो ब्रुवन्तो मृत्युता मृत्युसमर्थिः पुण्या समर्थिः सुमङ्गर्मास्तु असो भगवत्यम्बिका श्रीनाभभूषणिम्बिकायाः प्रियतां प्रियतां भगवत्यम्बिकायदयः तदिक्रावृणोहारसं विष्णोरसस्य वाजिनाः सुरभिनो मुखाहरत् प्रणायोगं सिद्धार्थतापोगिष्टामयोपवस्थानौर्जे तदादनमहिरणाय चक्षते यो वस्वतमरस्य वायुदरीवमादराः तस्मादरन्महर्षया जिन्वत आवो जनयथा जनाः हिरण्यवर्णा सुजयपावहा यास जातकस्य वो या सुद्राः अग्निनागर्भन्धत्रैविरूपास्थानावसज्ञस्यो न भवन्तु या साकं राजावर्णो याजमध्ये सत्यान्तरेपवस्सञ्जनानां मधुस्सु चक्षुजो या पावहा स्थानावसज्ञस्यो न भवन्तु शिवेन मा चक्षुषावस्यतावशिवया धनवोत्प्रजतत्वजन्मे सर्वागम् अग्निं वृक्षतो गवे वैमर्चो बलवजोर्दन्त भवमानसुवर्जनः पवित्रव्रतसनिः यत्पोदासमनादमा पुनन्दमादेव जनाः पुनन्दमनवोदिया पुनन्दविसायवः जातवेद पवित्रवद पवित्रेण पुनाहिमां शुक्रेण देवदैत्यदाग्ने कृत्वा कृतुमध्ये पवित्रमद्रियाग्निविकृतमन्दरा ब्रह्मतेन पुनीमहे उभाभ्याहां देवसविदः पवित्रेण सवेन जयितं ब्रह्म पुनीमहे वैश्वदेवी पुनदे देव्याः हृदयश्री भक्ति सर्वो वेदपृष्ठादयावदन्तशतमाद्येषु वैकिसावतयोरयिणां वैश्वारस्मवादप्राणो नेश्रोमयो भूहुद्यावापृथिविवयसा वयो विहृतावलीकीं नीतां जगद्भिस्सविदश्रिभिः वरिश्रेष्ठैर्देवनग्ने दक्षै पुनाकिमां येन देवा पुनत येनापो दिव्यं गताः देवदिव्येन ब्रह्मणा इदं ब्रह्मवरीवहे तस्मै सरस्वती दुःखे क्षीरकं सत्भिर्मधुदकं भावमाने स्वस्तगणैः सुदुःखाहि वयसति ऋषिभिसमृतोरसः ब्राह्मणे समुदं भावमाने सन्तुनाः इमलोदं कामान् समर्थयन्तुनाः देवे देवैः समावृताः भावमाने स्वस्तगणैः सुदुःखाहि प्रस्तुतः ऋषिभिः समृतो रसः ब्राह्मणे समृतकं गीतं येन देवा पवित्रेणात्मानं पुनर्दता तेन सहस्रतारेण भावमान्य पुनन्दमां प्राजापत्यं पवित्रं सदोद्यान् गण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहेन्द्रसुनीति सखमापराधसोमसस्यवर्ण समीज्य यमो राजा प्रवर्णान् पुनादवं जातवेदामूर्तें जावनादवं भुवस्वाः दक्षं यो रावणीमहे गातुं यज्ञाय हादं यज्ञमदैवे स्वस्त्रसुनाः स्वस्यमानुषेभ्यः ऊर्ध्वञ्जिगान्धन्नो शिवते संजतुष्पते ओं शान्तिः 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 वरुणाय नमः यथास्थानमृतिष्ठाय महागणनात्मानं संयोजयामि ईशानाय नमः तत्पुरुषाय नमः तत्पुरुषाय नमः घोराय नमः घोराय नमः घोराय नमः वामदेवाय नमः वामदेवाय नमः सत्योजाताय नमः सत्योजाताय ब्रह्मदेवताभ्यो नमः ओं वरुणाय नमः यथास्थानं प्रतिष्ठापयामि शोभनाब्दे क्षेमाय पुनरागमनाय च ध्रुपदां त्रिवेमुजानाः स्नात्वीमलादिवम् Itu dulu.
तत्साभ्यदर्पयामि हमिति प्राज्ञाग्निरुपत्न्योपवित्रमिन्नीस्य सत्यादिव्यन्तं देवी मावाहे ॐ ऐं ह्रीं श्रीमाता शक्तये नमः नमः ॐ जोहानसि ॐ ऐं ह्रीं श्रीं योहाननाथदेवी शामोमानस्पृहवरगङ्गामावदन्त्रियां सत्यदर्शनाभिज्ञाय नमः ॐ दूरानविघ्नहान्तमे नमामि किमुनिस्वरतारानायकसेवरा सुनमुखी मावीनोत्तमं ध्यायेत्परामपिना विद्यादेहान् मानेत्रेभ्यो नमः ध्यायामि आवाहयामि सम्पूजयामि ॐ ऐं ह्रीं श्रीं कालिकादेवी नमः ॐ दारादेवी नमः ॐ दुर्गसुन्दरी नमः ॐ भुवनेश्वरी नमः ॐ त्रिपुरभैरवी नमः ॐ सुन्दरमस्तादण्डिकादेवी नमः ॐ पकडां धूमाख्ये नमः पकडां किर्मा राजमादेव्ये नमः अमरात्मिका नमः दुर्गाय नमः महालक्ष्मी नमः सरस्वती नमः ॐ नागराजाय नमः ॐ नागभूषण्ये नमः ॐ ऐं ह्रीं लक्ष्मीं सदतीं सदवती कालिकादेवी स्वाहा ॐ लक्ष्मीं वरदीं सदतीं दारादेवी स्वाहा ॐ भैरवीं सदतीं सदतीं त्रिपुरसुन्दरी स्वाहा ॐ ऐं ह्रीं श्रीं भैरवीं सदतीं नमः भुवनेश्वरी स्वाहा ॐ भैरवीं सदतीं सदतीं दूरभैरवी स्वाहा ॐ भैरवीं सदतीं सदतीं छिन्नमस्तादेवी स्वाहा ॐ भैरवीं सदतीं सदतीं उमावती स्वाहा ॐ ऐं भैरवीं सदतीं सदतीं मरणां स्वाहा ॐ भैरवीं सदतीं सदतीं मरणां के स्वाहा ॐ भैरवीं सदतीं सदतीं वाजमानती स्वाहा ॐ भैरवीं सदतीं महा कमलात्मिकाय स्वाहा ॐ भैरवीं सदतीं दुर्गादेवी स्वाहा ॐ भैरवीं सदतीं सदतीं महालक्ष्मी स्वाहा ॐ भैरवीं सदतीं सरस्वती स्वाहा ॐ भैरवीं सदतीं सदतीं नागराज स्वाहा ॐ भैरवीं सदतीं नागभूषणी स्वाहा ॐ नागराजाय स्वाहा प्रवृत्ता और सर्वत्र स्वाहा हम ये उम्मीद रहे तुम्हारे ॐ ऐं ह्रीं श्रीं भैरवीं सदतीं सदतीं स्वाहा ॐ भैरवीं सदतीं सदतीं स्वाहा ॐ भैरवीं सदतीं सदतीं स्वाहा ॐ भैरवीं सदतीं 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 स्वाहा ॐ ऐं ह्रीं श्रीं मध्यपूर्वोक्तये एवं गुणविशेषेण विशिष्टाया ॐ मुद्रासनचरन्दवराजा चित्रादि शिवसुगन्धि पुरुषाभिसन्मोदराभिनयन्नामधेयानां मूलं वीरन्नामधेयसमहन्नवरुगन् सर्वकीर्तनानाम्यायाः ध्रुवनक्षत्रे कीर्तनानाम्याः तुलनचरप्रणव्यान्तरां सनुत्रितः सर्विन्नामधेयश्चन्द्रन्नामधेयस्य रूपीनामधेयनां उत्तरनक्षत्रप्रदीपनास्ताय प्रकाशपूर्वधरमयूरमृगन् प्रणितः राधयास्तादय सनोजातः सनुजानाम्याः कुमारस्वामिनामधेयनं वाक्यनाथनां धृनावकरसुनामधेयं सुब्रह्मण्यं शिवरत्नं शिवराजानां सर्वासिंहनामधेयानं धनेन्द्रनाथ कन्दस्वामिनां तस्य सकलकुटुम्बानां क्षेमाभिवृद्ध्यर्थम् आदिमधुरचापकस्त्रामपरिमितां मोदबाण सौभाग्यमरुणामतिशेखरणामभिनवगलसुन्दरी वन्दे ॐ ऐं ह्रीं श्रीं कालिकादेव्यासनाय नमः ॐ कालिकादेवीमूर्तये नमः ॐ कालिकादेव्यै नमः ॐ ऐं ह्रीं श्रीं हरये ह्रीं कालिकायै विद्महे सकलदेवीं सुरसानदेवीं हासिनी धीमहि सकलविन्दन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं ह्रीं श्रीं हरये कालिकायै विद्महे सकलदेवीं सुरसानवासिनी सकलदेवीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं ह्रीं श्रीं हरये कालिकायै विद्महे सकलदेवीं सुरसानवासिनी धीमहि सकलदेवीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं ह्रीं श्रीं हिरण्यवर्णां हरिणीं स्वर्णरजतसुधां चन्द्रां धन्मयी लक्ष्मीं जातवेदो मावः श्रीं ह्रीं ऐं ॐ गहाररूपाय स्वाहा ॐ ऐं ह्रीं श्रीं रामावः श्रीं ह्रीं ऐं ॐ कल्याणी स्वाहा ॐ ऐं ह्रीं श्रीं अस्वभूभारतमत्यां सच्चिदानन्दप्रबोधिनीं श्रियन्ते उपपये श्रीमादेवीर्जुतां श्रीं ह्रीं ऐं ॐ कल्याणगुणशालिन्ये स्वाहा ॐ ऐं ह्रीं श्रीं गां सौस्मितां हिरण्यं प्रामारामात्राञ्जलन्तीं तृप्तां तर्पयन्तीं श्रीं ह्रीं ऐं ॐ कल्याणदैनिलयाय स्वाहा ॐ ऐं ह्रीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं प्रियं दोहे देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर् श्रीं ह्रीं ऐं ॐ कमनीयाय स्वाहा ॐ ऐं ह्रीं श्रीं आदित्यवर्णे तपसोदजातो वनस्पतिस्तववृक्षोदबिल्वः तस्य बलान्तप्रशान्तन्तुमायान्तराया सभाग्य श्रीं ह्रीं ऐं ॐ कलावद्ये स्वाहा ॐ ऐं ह्रीं श्रीं उपैर्वान् देवसखकीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृत्युं ददातु मे श्रीं ह्रीं ऐं ॐ कमलाक्ष्ये स्वाहा ॐ ऐं ह्रीं श्रीं शुद्धिभाषामलाञ्जेष्टालक्ष्मीर्नाशयाम्यहम् अभूतिमत्
समृत्तिञ्च सर्वा श्रीं क्रीं ऐं कल्मषज्ञे स्वाहा ॐ ऐं क्लीं श्रीं चतुर्द्वारान्तरादशानित्यपुष्टाङ्गरेशिनी श्रीं सर्वभूतानां श्रीं क्रीं ऐं करुणार्धसागराय स्वाहा ॐ ऐं क्लीं श्रीं मनसकाममाभूतिं वाचसत्यमसीमहे वसूनां रूपमन्नस्य मे श्रीं क्रीं ऐं कदम्बहाननावासाय स्वाहा ॐ ऐं क्लीं श्रीं सर्वमेन प्रजाभूतामयि सम्भवहर्तमाश्रयं वासे मे कुले मातरं श्रीं क्रीं ऐं कदम्बकुसुमप्रियाय स्वाहा ॐ ऐं क्लीं श्रीमावसृजन्तसिक्तानि सिक्कीदोषमे गृहेण देवी मातरश्रियं श्रीं क्रीं ऐं कन्दर्पविद्याय स्वाहा ॐ ऐं क्लीं श्रीं मातरामुच्चरणीं पुष्टिं स्वर्णाहां निर्मालिनीं सूर्यां श्रीं क्रीं ऐं कदं कन्दर्पजनः वाङ्गवीचनाय स्वाहा ॐ ऐं क्लीं श्रीमात्रां विस्करणीं यष्टिं पिङ्गलाहां वर्तमालिनीं चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं कर्पूरवीडिसौरभ्यखल्लुलसौत्तराय स्वाहा ॐ ऐं क्लीं श्रीं ताम्बावगजातवेदो लक्ष्मीमनपहामिनीं यस्यां हिरण्यं प्रभूतं विजयपुरुषानहं श्रीं क्रीं ऐं खलिदोषकराय स्वाहा ॐ ऐं क्लीं श्रीं हिरण्यवर्णां हिरण्यं स्वर्णरजसुतां चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो मावह श्रीं क्रीं ऐं कञ्जलोचनाय स्वाहा ॐ ऐं क्लीं श्रीं ताम्बावगजातवेदो लक्ष्मीमनपहामिनीं यस्यां हिरण्यं पुरुषानहं श्रीं क्रीं ऐं कर्मविग्रहाय स्वाहा ॐ ऐं क्लीं श्रीं स्वरूपाणतमभ्यां सच्चिदानन्दप्रबोधिनीं श्रियं देवी भगवे श्रीमादेवी श्रीं क्रीं ऐं कर्मादिसाक्षिणी स्वाहा ॐ ऐं क्लीं श्रीं कामोस्मितां हिरण्यप्राहारमात्राञ्जलन्तीं तत्तां तर्पयन्तीं पद्मेन सितां पद्मवर्णां श्रीं क्रीं ऐं कारयित्री स्वाहा ॐ ऐं क्लीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोहे देवजुष्टामुदारां तापत्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य दां श्रीं क्रीं ऐं कर्मबलप्रदायै स्वाहा सा ॐ ऐं क्रीं श्रीं साङ्गायै सायुधायै सशक्ति सपरिवारायै कालिका देव्यै नमः ॐ ऐं क्रीं श्रीं गायै लह्रीं कालिकायै विद्महे ह्रीं सुखानवासिन्यै धीमहि सकलह्रीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं क्रीं श्रीं कालिका देव्यै पूर्णायै वौषणीम् कालिकादेवी नमः दीपं दर्शयामि ॐ कालिकादेवी नमः ॐ ऐं क्रीं श्रीं कालिकादेवी नमः दीपं दर्शयामि ॐ कालिकादेवी ॐ कालिकादेवी प्रीयतां ओम आनंदाय मा धर्माय मा ज्ञानाय धारादेवी आसनाय मा धारादेवी मूर्तये नमः ओम ऐं क्लीं श्रीं गायै लक्ष्मीं धाराय विद्महे घातवती महोग्रधाराय धीमहि सकलह्रीं तन्नो धारा प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीं गायै लक्ष्मीं धाराय विद्महे घातवती महोग्रधाराय धीमहि सकलह्रीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीं गायै लक्ष्मीं धाराय विद्महे घातवती विद्महे सकलह्रीं महोग्रधाराय धीमहि सकलह्रीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीं आदित्यवर्णे सरस्वतीजातो वनस्पतिस्तव वृक्षोदुर्गः श्रीं क्रीं ऐं मेघारूपाय स्वाहा ओम ऐं श्रीं क्रीं ऐं मेघाक्षर्ये स्वाहा ओम ऐं लक्ष्मीर्नाशयाम्यहम् श्रीं क्रीं ऐं मेघानेक्षराकृत्ये स्वाहा ओम ऐं क्लीं श्रीं चन्द्रद्वारान्तरादर्शानित्यपुष्टाङ्गरेशिनीः ईश्वरीं सर्वभूतानां स्वामिभवक्वे श्रियं श्रीं क्रीं ऐं एतदुद्देश्याय स्वाहा ओम ऐं क्लीं श्रीं पदूनां रूपमन्नस्मै श्री श्रेयतां यशाः श्रीं क्रीं ऐं मेघानन्दचिताकृत्ये स्वाहा ओम ऐं क्लीं श्रीं कर्तमेन प्रजाभूतामि सम्भवहर्तमाश्रयं वासे मे कुले मातरं श्रीं क्रीं ऐं मेघविद्याहमाबोध्याय स्वाहा ओम ऐं क्लीं श्रीमावसृजन्तसिक्तानि सिक्लीदोषमे गृहे देवी मातरश्रियं वासे मे कुले श्रीं क्रीं ऐं एहवत्तिमदार्चिताय स्वाहा ओम ऐं क्लीं श्रीमात्रा पुष्करणीं पुष्टिं स्वर्णाहां जयमालिनीं सूर्यां धर्मीं लक्ष्मीं श्रीं क्रीं ऐं वेदाधिरुद्यादाय स्वाहा
ओम ऐं क्लीं श्रीं क्रीं ऐं ओम एषणारहितदाय स्वाहा ओम ऐं क्लीं श्रीं महामागजावेदो लक्ष्मीमनवहामिनीं यस्यां ब्रह्मौतं विन्देयं पुरुषानहं श्रीं क्रीं ऐं ओम वेलासुगन्धिजुगराय स्वाहा ओम ऐं क्लीं श्रीं हिरण्यवर्णामहरणीं स्वार्णरसतत्रां चन्द्रां षण्मयी लक्ष्मीं जातवेदो मावह श्रीं क्रीं ऐं ओम एनगूढविनाशिनी स्वाहा ओम ऐं क्लीं श्रीं महामागजावेदो लक्ष्मीमनवहामिनीं श्रीं क्रीं ऐं ओम एकभोगाय स्वाहा ओम ऐं क्लीं श्रीमत्स्वरूपमृतमत्यां दक्षिणादप्रबोधिनीं प्रियन्ते रूपक्वे श्रीमादेवी श्रीं क्रीं ऐं ओम एकरसाय स्वाहा ओम ऐं क्लीं श्रीं भांसोऽसितां हिरण्यप्राहारां मात्राञ्जलन्तीं तृप्तां दर्शयन्तीं पद्मे स्थितां पद्मवर्णां श्रीं क्रीं ऐं ओम एकैश्वर्यप्रदायिनी स्वाहा ओम ऐं क्लीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां त्वां ऋणे श्रीं क्रीं ऐं एकादपत्रसाम्राज्यप्रदाय स्वाहा ओम ऐं क्लीं श्रीमादित्यवर्णे तपसो जातो वनस्पतिस्तव वृक्षोदविल्वहादस्य पदार्थपसानन्दमाय श्रीं क्रीं ऐं ओम एकानन्दपूजिताय स्वाहा ओम ऐं क्लीं श्रीं वैद्यमान् देवसः कीर्तिच्वणिना सह प्रादुर्भूतोऽस्मिराक्षेऽस्मिन् श्रीं क्रीं ऐं ओम एदमानप्रभाय स्वाहा ओम ऐं क्लीं श्रीं शुद्धिवासामलाञ्जयठामलक्ष्मीर्नाशयाम्यहं मभूतिमसमृत्तिञ्च सर्वा श्रीं क्रीं ऐं ओम एकजगदीश्वर्यै स्वाहा ओम ऐं क्लीं श्रीं गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्गरीषिणीः ईश्वरीं श्रीं क्रीं ऐं ओम एकप्रभावशालिन्यै स्वाहा ओम श्रीं क्रीं ऐं ओम एकवीरासंसेव्याय स्वाहा ओम ऐं क्लीं श्रीं वाजसत्यमसीमहे पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः श्रीं क्रीं ऐं ओम एकप्रभावशालिन्यै स्वाहा ओम ऐं क्लीं श्रीं सांगायै सायिदायै सशक्ति सपरिवारायै गायै लह्रीं तारायै विद्महे सहस्रीं महोत्रधारायै धीमहि सगरीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीं धारादेव्यै पूर्णायै वौषड् ओम धारादेव्यै नमः धूमान्त्रापयामि ओम धारादेव्यै नमः ओम ऐं क्लीं श्रीं धारादेव्यै नमः दीपं दर्शयामि ओम ऐं क्लीं श्रीं धारादेव्यै नमः निवेदयामि ओम ऐं क्लीं श्रीं धारादेव्यै नमः नीलाञ्जनदीपं दर्शयामि अनेन दिव्यमङ्गलहो धारादेवी प्रियताम् ओम त्रिपुरसुन्दर्यासनाय नमः और अर्थ ओम ऐं त्रिपुरदेवी च विद्महे क्लीं गावेत्री धीमहि सौः तन्नः प्रचोदयात् स्वाहा ओम ऐं त्रिपुराय च विद्महे क्लीं गावेत्री धीमहि सौः तन्नः प्रचोदयात् स्वाहा ओम ऐं त्रिपुराय विद्महे क्लीं गावेत्री सौः तन्नः प्रचोदयात् स्वाहा ओम हेलक्लीं कलक्लीं सकलें त्रिपुरसुन्दर्ये स्वाहा ओम ऐं क्लीं श्रीं कर्तमेन प्रजाभूता वै सम्भवकर्तमा श्रियं वासे मे कुले मातरम् श्रीं क्रीं ऐं ओम ईहाररूपाय स्वाहा ओम ऐं क्लीं श्रीं मातरसिद्धानि चिक्लीदोषमे गृहेन्द्र देवी मातरश्रियं श्रीं क्रीं ऐं ओम ईशित्रिये स्वाहा ओम ऐं क्लीं श्रीं मातरां शरणीं वृत्तिं स्वर्णां व्यवहारिणीं श्रीं क्रीं ऐं ओम ईक्षितार्थप्रदायिनी स्वाहा ओम ऐं क्लीं श्रीं मातरां वितरणीं यष्टिं पिङ्गलां रत्नमालिनीं चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं ओम ईकृतविद्येस्याय स्वाहा ओम ऐं क्लीं श्रीं महामागजातवेदो लक्ष्मीमनवहामिनीं यस्यां हिरण्यप्रभुदङ्गावो दास्यो स्वाहान् विद्येयं श्रीं क्रीं ऐं ओम ईश्वरत्वविदायिनी स्वाहा ओम ऐं क्लीं श्रीं हिरण्यवर्णां हरणीं स्वर्णरजतसुतां चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं ओम ईशानादिब्रह्ममयी स्वाहा ओम ऐं क्लीं श्रीं महामागजातवेदो लक्ष्मीमनवहामिनीं यस्यां हिरण्यं विद्येयं कामस्व श्रीं क्रीं ऐं ओम ईशब्दादर्थसिद्धिदाय स्वाहा ओम ऐं क्लीं श्रीं मत्स्वरूपात्मत्यां दक्षिणादप्रबोधिनीं श्रियन्ते उपक्वये श्रीमादेवी श्रीं क्रीं ऐं ओम ईक्षित्रिये स्वाहा ओम ऐं क्लीं श्रीं भांसोऽसितां हिरण्यप्राहारां मात्राञ्जलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां श्रीं क्रीं ऐं ओम ईश्वरसृष्टाण्डकोटिये स्वाहा ओम ऐं क्लीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोहे देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर् श्रीं क्रीं ऐं ओम ईश्वरवल्लभाय स्वाहा ओम ऐं क्लीं श्रीं आदित्यवर्णे तपसोऽपि जातो वनस्पतिस्थो वृक्षोदविद्वहादस्य पदार्थसानन्दु श्रीं क्रीं ऐं ओम ईडिताय स्वाहा ओम ऐं क्लीं श्रीं वैद्यमान्
कीर्तिश्चमणिनाथः प्राकृतभूतोऽस्मि राष्ट्रेऽस्मि श्रीं क्रीं ऐं ओं ईश्वरार्थाङ्गशरीराय स्वाहा ॐ ऐं क्रीं श्रीं शुद्धिपादामराञ्जेषामलक्ष्मीर्नाशयाम्यहम् अपूतिमसमस्तिञ्च सर्वा श्रीं क्रीं ऐं ओं ईशादिदेवताय स्वाहा ॐ ऐं क्रीं श्रीं चत्वारान्तरादर्शामि श्रीं क्रीं ऐं ओं ईश्वरप्रेणहर्ये स्वाहा श्रीं क्रीं ऐं ओं ईशताण्डवसाक्षिण्ये स्वाहा ॐ ऐं क्रीं श्रीं कर्तमेन प्रजाभूतामि सम्भवकर्तमा श्रियं वासय मे कुले श्रीं क्रीं ऐं ओं ईश्वरोत्सङ्गनिलयाय स्वाहा ॐ ऐं क्रीं श्रीं मामसृजन्तचित्तानि चित्रीतवसमे गृहेण च देवी मातरस्य श्रियं वासय मे श्रीं क्रीं ऐं ईदिबाधाविनाशिन्ये स्वाहा ॐ ऐं क्रीं श्रीं मातरां कर्मणि कृतिं स्वर्णाः निर्मालिनीं सूर्यां निर्मयी लक्ष्मीं श्रीं क्रीं ऐं ओं ईशाविरहिताय स्वाहा ॐ ऐं क्रीं श्रीं मातरां विष्करणीं पिङ्गलाः पद्मालिनीं चन्द्रां निर्मयी लक्ष्मीं जातवेदो श्रीं क्रीं ऐं ओं ईशशक्ते स्वाहा ॐ ऐं क्रीं श्रीं मातरावेदो लक्ष्मीं नरहामीं यस्यां हिरण्यप्रभूतं कावं जय पुरुषानहं श्रीं क्रीं ऐं ईशस्मिताननायै स्वाहा सांगायै सायुधायै सशक्ति सपरिवाराय गायै लक्ष्मीं क्लीं गामै त्रिपुराय विद्महे ह्रीं क्लीं गामै धीमहि सकलह्रीं सौदो संलग्ना प्रचोदयात् स्वाहा ॐ त्रिपुरसुन्दरीम्बिकायै पूर्णायै औषध ॐ ऐं क्लीं श्रीं त्रिपुरसुन्दरीम्बिकायै पूर्णायै औषध ॐ ऐं क्लीं श्रीं त्रिपुरसुन्दर्यै नमः धूपमात्रापयामि ॐ त्रिपुरसुन्दर्यै नमः दीपं दर्शयामि ॐ त्रिपुरसुन्दर्यै नमः निवेदयामि ॐ त्रिपुरसुन्दर्यै नमः आचमनीयं समर्पयामि अनेन दिव्यमङ्गलहोमेन भगवति त्रिपुरसुन्दरीम्बिका प्रीयताम् अनेन दिव्यमङ्गलहोमेन भगवति त्रिपुरसुन्दरी प्रीयताम् ॐ भुवनेश्वर्यासनान् ॐ भुवनेश्वरीमूर्तये नमः ॐ ऐं क्रीं श्रीं ह्रायै लक्ष्मीं नारायण विद्महे कासायलह्रीं भुवनेश्वरीमहे सकलीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं क्रीं श्रीं ह्रायै लक्ष्मीं नारायण विद्महे कासायलह्रीं भुवनेश्वरीमहे सकलीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं क्रीं श्रीं ह्रायै लक्ष्मीं नारायण विद्महे कासायलह्रीं भुवनेश्वरीमहे सकलीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं क्रीं श्रीं हिरण्यवर्णां हरिणीं स्वामवज्रस्रां चन्द्रां निर्मयी लक्ष्मीं श्रीं क्रीं ऐं ॐ लहाररूपाय स्वाहा ॐ ऐं क्रीं श्रीं तामाभ्यजातवेदो लक्ष्मीमनवहामिनीः यस्यां हिरण्यपिण्डेऽगावस्वं श्रीं क्रीं ऐं ॐ ललिताय स्वाहा ॐ ऐं क्रीं श्रीं अश्वपूर्वादनमस्यां श्रीमादेवी श्रीं क्रीं ऐं ॐ लक्ष्मीवाणिनिषेविताय स्वाहा ॐ ऐं क्रीं श्रीं महाभोगितां हिरण्यप्राहारामात्राञ्जलन्तीं श्रीं क्रीं ऐं ॐ लाजन्ये स्वाहा ॐ ऐं क्रीं श्रीं देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेन सितां त्वां प्रणये श्रीं क्रीं ऐं ॐ ललनारूपाय स्वाहा ॐ ऐं क्लीं श्रीं आदित्यवर्णे तपसोति जातो वनस्पतिस्तव वृक्षोदविल्वाहनस्य बलान्तपसारतन्तुमायान्तरायास्यास्य श्रीं क्रीं ऐं ॐ लसत्ताडिमी पाडलाय स्वाहा ॐ ऐं क्लीं श्रीं वैदिमान् देवककीर्तिश्चमणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेषु श्रीं क्रीं ऐं ॐ ललन्दिकालसत्पालाय स्वाहा ॐ ऐं क्लीं श्रीं लक्ष्मीर्नाशयाम्यहम् अपूतिमसमृतिञ्च सर्वान्नतमे श्रीं क्रीं ऐं ॐ ललाटराजिताय स्वाहा ॐ ऐं क्लीं श्रीं चन्द्रद्वारान्तरादर्शां नित्यपुट्टाङ्गरीशिनीं ईश्वरीं श्रीं क्रीं ऐं ॐ लक्षणोच्चदिव्याङ्गे स्वाहा ॐ ऐं क्लीं श्रीं मनसत्तामहाभूतिं वाचसत्यमधीमहे वधूनां रूपमन्नस्य मे श्रीश्रयदा श्रीं क्रीं ऐं ॐ लक्षकोट्यण्डनायिकाय स्वाहा ॐ ऐं क्लीं श्रीं कर्तमेन प्रजाभूतामि सम्भवहर्तमा श्रियं वासे मे कुले श्रीं क्रीं ऐं ॐ लक्ष्यार्थाय स्वाहा ॐ ऐं क्लीं श्रीं मामसृजन्तचित्तानि चिक्लीरोचमे गृहे देवी मातरस्य श्रियं श्रीं क्रीं ऐं ॐ लक्षणागम्याय स्वाहा ॐ ऐं क्लीं श्रीं मातरं श्रीं क्रीं ऐं ॐ लत्तकामाय स्वाहा ॐ ऐं क्लीं श्रीं मातरं विष्करणीं
पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवे श्रीं क्रीं ऐं ओ लतातनवे स्वाहा ॐ ऐं क्रीं श्रीं परमहामिनीं यस्यां हिरण्यं प्रभूतङ्गावो दास्यो स्वाहा विन्दे पुरुषानहं श्रीं क्रीं ऐं ओ ललामराजरिकाय स्वाहा ॐ ऐं क्रीं श्रीं हिरण्यवर्णां हिरण्यं सुवावरजसृजां चन्द्रां हिरण्मयी लक्ष्मीं जातवे श्रीं क्रीं ऐं ओ लम्बिमुक्तालताञ्जिताय स्वाहा ॐ ऐं क्रीं श्रीं महामाहजातवे लक्ष्मी परमहामिनीं यस्यां हिरण्यं विन्दे महावस्वपुरुषानहं श्रीं क्रीं ऐं ओ लम्बोदरप्रसवे स्वाहा ॐ ऐं क्रीं श्रीं वत्सपूर्वाणतमत्यां दक्षिणादप्रबोधिनीं श्रियन्ते विभवे श्रीं क्रीं ऐं ओ लभ्याय स्वाहा ॐ ऐं क्रीं श्रीं हांसोऽस्मितां हिरण्यप्राणामात्राञ्जलन्तीं तृप्तां तर्पयन्ति पद्मे सिता पद्मवर्णां श्रीं क्रीं ऐं ओ लज्जाढ्याय स्वाहा ॐ ऐं क्रीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोहे देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां श्रीं क्रीं ऐं ॐ लयवर्जितायै स्वाहा सांगायै सायुधायै सशक्ति सपरिवारायै ह्यै लह्रीं नारायण विद्महे धनसहस्रह्रीं भुवनेश्वरी धीमहि सहस्रह्रीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं क्रीं ह्रीं भुवनेश्वरीं विगायै पूर्णायै वौषधे ॐ ऐं क्रीं ह्रीं भुवनेश्वरीं विगायै नमः ॐ ऐं क्रीं ह्रीं भुवनेश्वरी नमः धूमाग्रावयामि ॐ ऐं क्रीं ह्रीं भुवनेश्वरी नमः दीपं दर्शयामि ॐ ऐं क्रीं ह्रीं भुवनेश्वरी नमः नीलाञ्जनदीपं दर्शयामि ॐ ऐं क्रीं ह्रीं भुवनेश्वरीं नमः अनेन दिव्यमङ्गलहोमेन भगवती भुवनेश्वरीं प्रीयताम् ॐ ऐं क्रीं त्रिपुरभैरव्यासनाय नमः त्रिपुरभैरवीमूर्तये नमः ॐ ऐं क्रीं श्रीं गायै लह्रीं त्रिपुराय विद्महे गासालह्रीं भैरवी सक्रीं तन्नो देवी प्रचोदयात् श्रीं क्रीं ऐं ॐ त्रिपुरभैरवी स्वाहा ॐ ऐं क्रीं श्रीं गायै लह्रीं त्रिपुराय विद्महे गासालह्रीं भैरव्य धीमहि सक्रीं तन्नो देवी प्रचोदयात् श्रीं क्रीं ऐं ॐ त्रिपुरभैरवी स्वाहा ॐ ऐं क्रीं श्रीं गायै लह्रीं त्रिपुराय विद्महे गासालह्रीं भैरव्य धीमहि सक्रीं तन्नो देवी प्रचोदयात् श्रीं क्रीं ऐं ॐ त्रिपुरभैरवी स्वाहा ॐ ऐं क्रीं श्रीं आदित्यवर्गे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽधि श्रीं क्रीं ऐं ॐ क्रीङ्गाररूपाय स्वाहा ॐ ऐं क्रीं श्रीं वैद्यमान् देवसः कीर्तिसमयनाशः प्रादुर्भूतो विराट्रेऽस्मिन् कीर्तिमन्त्रिं ददातु मे श्रीं क्रीं ऐं ॐ क्रीङ्गारलीलाय स्वाहा ॐ ऐं क्रीं श्रीं शुद्धिवासां श्रीं क्रीं ऐं ॐ क्रीं पदप्रियाय स्वाहा ॐ ऐं क्रीं श्रीं चन्द्रद्वारान्तरादर्शां नित्यपुष्टाङ्गरीशिनीं ईश्वरीं सर्वभूतानां श्रीं क्रीं ऐं ॐ क्रीङ्गारबीजाय स्वाहा ॐ ऐं क्रीं श्रीं मनसकामाभूतिवाचसत्यमधीमहि वसूनां रूपमन्नस्य मयि श्रीश्रयतां श्रीं क्रीं ऐं ॐ क्रीं क्रीङ्गारमन्त्राय स्वाहा ॐ ऐं क्रीं श्रीं तत्त्वमेन प्रजाभूतामीशं प्रवहर्तमाश्रयं वासे मे कुले मातरम् श्रीं क्रीं ऐं ॐ क्रीङ्गारदक्षिणाय स्वाहा ॐ ऐं क्रीं श्रीं वासुदेवसिद्धानि चित्तीतवसमे देवी मातरश्रियं श्रीं क्रीं ऐं ॐ क्रीङ्गारजपसुप्रीताय स्वाहा ॐ ऐं क्रीं श्रीं मातरां करणीं बुद्धिं स्वर्णां निर्वालिनीं श्रीं क्रीं ऐं ॐ क्रीं मध्ये स्वाहा ॐ ऐं क्रीं श्रीं मातरां विस्तरणे व्यक्तिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेद श्रीं क्रीं ऐं ॐ क्रीं विभूषणाय स्वाहा ॐ ऐं क्रीं श्रीं महामाहजातवेद लक्ष्मी परमहामिनीं यस्यां हिरण्यं प्रभूतङ्गावो दास्यो स्वाहा श्रीं क्रीं ऐं क्रीं शीलाय स्वाहा ॐ ऐं क्रीं श्रीं हिरण्यवर्णां स्वामरजतस्रतां चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो मावः श्रीं क्रीं ऐं ॐ क्रीं पदाराध्याय स्वाहा ॐ ऐं क्रीं श्रीं कामावजातवेदो लक्ष्मी परमहामिनीं यस्यां हिरण्यं विद्येयं श्रीं क्रीं ऐं क्रीं गर्भाय स्वाहा ॐ ऐं क्रीं श्रीं अस्वरूपावतमध्यां दक्षिणादप्रबोधिनीं श्रियन्ते विभक्वये श्रीमाते विरुद्धतां श्रीं क्रीं ऐं क्रीं पदापिताय स्वाहा ॐ ऐं क्रीं श्रीं महांसोऽस्मितां हिरण्यप्राणामात्रां ज्वलन्तीं श्रीं क्रीं ऐं ॐ क्रीङ्गारवाच्याय स्वाहा ॐ ऐं क्रीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं प्रियं लोहे देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां
त्वां प्रणय श्रीं क्रीं ऐं क्रींकारपूज्याय स्वाहा ॐ ऐं क्रीं श्रीमादित्यवर्णे तपसोदिजातो वनस्पतिस्थवृक्षोदविद्वाहानस्य बलान्तरमान्तराय सवाख्या श्रीं क्रीं ऐं ॐ क्रींकारपीडिकाय स्वाहा ॐ ऐं क्रीं श्रीं वैष्णवान्देवतः कीर्तिश्चमनिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमत्यं श्रीं क्रीं ऐं क्रींकारवेद्याय स्वाहा ॐ ऐं क्रीं श्रीं शुद्धिवासामनाथ्यलक्ष्मीर्नाशयाम्यहं अभूतिमसमृत्युञ्च सर्वा श्रीं क्रीं ऐं क्रींकारचिन्त्याय स्वाहा ॐ ऐं क्रीं श्रीं नन्दद्वारान्दुरादर्शानित्यपुष्टाङ्गरेशिनीः ईश्वरीकं सर्वभूतानां त्वामिव श्रीं क्रीं ऐं क्रीं मय्ये स्वाहा ॐ ऐं क्रीं श्रीं मलसकाम्मा भूतिं वाचसत्यमसीमहे वसूनां रूपमन्नस्य महे श्रीं क्रीं ऐं क्रीं शरीरण्ये स्वाहा सांगाये सायुधाये सशक्ति सपरिवाराय शैलश्रीं त्रिपुराय विद्महे गासलक्ष्मीं भैरवीर्धीमहि सकलश्रीं तन्नो देवी प्रचोदयात् श्रीं क्रीं ऐं ॐ त्रिपुरभैरव्यै पूर्णायै वौषड ॐ ऐं क्रीं क्रीं त्रिपुरभैरव्यै नमः ॐ त्रिपुरभैरव्यै नमः धूपमाग्रापयामि ॐ त्रिपुरभैरव्यै नमः दीपं दर्शयामि ॐ त्रिपुरभैरव्यै नमः निवेदयामि ओम त्रिपुरभैरव्यै नमः आचमनीयं समर्पयामि ओम त्रिपुरभैरव्यै नमः अनेन दिव्यमङ्गल ओम त्रिपुरभैरवी प्रीयताम् ओम ऐं क्रीं चिन्नमस्ता देव्यासना नमः चिन्नमस्ता चण्डिका देव्यै नमः ओम ऐं क्रीं श्रीं वैरोजन्य विद्महे सहस्रक्रीं चिन्नमस्ता धीमहि सकल तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं क्रीं श्रीं लक्ष्मी वैरोजन्य विद्महे सहस्रक्रीं चिन्नमस्ता धीमहि सकलक्रीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं क्रीं श्रीं गायत्री लक्ष्मीं वैरोजन्य विद्महे सहस्रक्रीं चिन्नमस्ता धीमहि सकलक्रीं तन्नो देवी प्रचोदयात् स्वाहा श्रीं क्रीं ऐं ॐ चिन्नमस्ता देवी स्वाहा ॐ ऐं क्रीं श्रीं कर्तमेन प्रजाभूतामयी सम्भवहर्तमा श्रियं वासिनीले मातरपद्ममालिनीं श्रीं क्रीं ऐं ॐ क्रीं हाररूपाय स्वाहा ॐ ऐं क्रीं श्रीं मावसिदन्सिद्धानि सिक्खिदमे गृहे निजते मातरज्ञ श्रियं वाचय मे कुले श्रीं क्रीं ऐं ॐ हलकृत्पूजिताय स्वाहा ॐ ऐं क्रीं श्रीं मातरं श्रीं स्वर्णाः हेमालिनी सूर्याग्निमयी लक्ष्मी जातवेदो मावः श्रीं क्रीं ऐं ॐ हरिनेच्छनाय स्वाहा ॐ ऐं क्रीं श्रीं मात्वान्निष्करणीं यष्टीं पिङ्गलाः पद्ममालिनी चन्द्राग्निमयी लक्ष्मी जातवेदो मावः श्रीं क्रीं ऐं ॐ हरप्रियाय स्वाहा ॐ ऐं क्रीं श्रीं ताम्नावजातवेदो लक्ष्मीमनवहामिनीं यस्यां हिरण्यं प्रपूदङ्गावो दास्यो स्वाहा विदे पुरुषानकं श्रीं क्रीं ऐं ॐ हराराध्याय स्वाहा ॐ ऐं क्रीं श्रीं हरिणी स्वामरजसर्वां चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो महावः श्रीं क्रीं ऐं ॐ हरिब्रह्मेन्द्रसेविताय स्वाहा ॐ ऐं क्रीं श्रीं ताम्नावजातवेदो लक्ष्मीमनवहामिनीं यस्यां हिरण्यं विद्येयं कामस्वं श्रीं क्रीं ऐं ॐ हरारूढासविदाङ्ग्रियै स्वाहा ॐ ऐं क्रीं श्रीमन्स्वरूपान्तरभ्यन्तनाथ प्रबोधिनीं प्रियन्ते भुवक्वे श्रीमादेवी श्रीं क्रीं ऐं ॐ हयमेरसमर्जिताय स्वाहा ॐ ऐं क्रीं श्रीं महासंस्थितां हिरण्यप्राहारमात्राञ्जुलन्तीं सप्तां तर्पयन्तीं श्रीं क्रीं ऐं हर्यच्छवाहनाय स्वाहा ॐ ऐं क्रीं श्रीं चन्द्राप्रभासां विसुतां ज्वलन्तीं श्रियं लोहे देवजुष्टावतारां तामग्निनीं शरणमहं प्रपद्ये लक्ष्मीर् श्रीं क्रीं ऐं ॐ हंसवाहनाय स्वाहा ॐ ऐं क्रीं श्रीमादित्याग्ने तपसोदिजातो वनस्पतिस्थवृक्षोदविद्वाहानस्य बलान्तरसातन्तमायान्तराय सवाख्या श्रीं क्रीं ऐं हरदानवाय स्वाहा ॐ ऐं क्रीं श्रीं विनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मि कीर्तिमत्यं ददातु मे श्रीं क्रीं ऐं ॐ हत्यादिपापसमन्ये स्वाहा ॐ ऐं क्रीं श्रीं त्रिपुरासामनान्येच्छां लक्ष्मीर्नाशयाम्यहम् अभूतमसमृद्धिं श्रीं क्रीं ऐं हरितस्वादिसेविताय स्वाहा ॐ ऐं क्रीं श्रीं क्रीं ऐं हस्तिकुम्भोत्तुङ्गभुजाय स्वाहा ॐ ऐं क्रीं श्रीमनसङ्गामाभूतिं वाचसत्यमसीमहे वसूनां रूपमन्नस्य महे श्रीं क्रीं ऐं हस्तिकृत्तिप्रियाङ्गनाय स्वाहा ॐ ऐं क्रीं श्रीं कर्तमेन प्रजाभूतामयी सम्भवहर्तमा श्रियं वासे मे कुले श्रीं क्रीं ऐं ॐ हरिद्रा कुङ्कुमादिताय स्वाहा ॐ ऐं क्रीं श्रीमावसिदन्तसिद्धानि सिद्धिदोषमे गृहे निजदेवी मातरज्ञ श्रियं श्रीं क्रीं ऐं हरियस्वात्मरार्पिताय स्वाहा ॐ ऐं क्रीं श्रीमात्रां पुष्करिणीं
श्री स्वर्णाहां देवमालिनी पूज्यां हिरण्मयी लक्ष्मी श्री ह्रीं ऐं ओं हरिगे शक्तिये स्वाहा ओं ऐं ह्रीं श्रीमात्रा विस्तरणे व्यक्तिगणाः पद्मालिनी चन्द्रां हिरण्मयी लक्ष्मी जातवेदो महावः श्री ह्रीं ऐं ओं आदि विद्याय स्वाहा ओम ऐं ह्रीं श्रीं जातवेदो लक्ष्मी मनवहामिनी यस्यां हिरण्यं प्रभुदङ्गाभो दास्यो स्वाहा विद्ये श्री ह्रीं ऐं कालामदलसायै स्वाहा सांगायै सायिदायै सशक्ति सपरिवारायै ध्यायेयी लक्ष्मीं वैरोचन्य विद्महे गासगरलीं सन्नमस्ताय धीमहि सगरं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं ह्रीं नमस्तादेवी नमः ओम ऐं ह्रीं नमस्तादेवी नमः दीपं दर्शयामि ओम नमस्तादेवी नमः निवेदयामि ओम ऐं ह्रीं नमस्तादेवी नमः ओम ऐं ह्रीं श्रीं नमस्तादेवी प्रियदां धूमावत्यात्मूर्तये नमः ओम ऐं ह्रीं श्रीं भैरवी धूमावत्ये विद्महे गासगरलीं संहारणे धीमहि तन्नो धूमा प्रचोदयात् स्वाहा ओम ऐं ह्रीं श्रीं भैरवी धूमावत्ये विद्महे गासगरलीं संहारणे धीमहि तन्नो सगरलीं तन्नो देवी प्रचोदयात् स्वाहा ओम धूमावत्ये भैरवी धूमावत्ये विद्महे गासगरलीं संहारणे धीमहि सकलग्रीं तन्नो धूमा प्रचोदयात् स्वाहा ओम ऐं ह्रीं श्रीं हरिणीं स्वाहा लक्ष्मीं जातवेदो महावः श्री ह्रीं ऐं ओं गहसहार रूपाय स्वाहा ओम ऐं ह्रीं श्रीं जातवेदो लक्ष्मी मनवहामिनी यस्यां हिरण्यं श्री ह्रीं ऐं ओं पुरुषानं श्रीं सर्वज्ञाय स्वाहा ओम ऐं ह्रीं श्रीं स्वरूपादमत्यां सच्चिदानन्दप्रबोधिनीं श्रियं देवपक्वे श्रीमादेवी श्री ह्रीं ऐं ओं सर्वेस्यै स्वाहा ओम ऐं ह्रीं श्रीं महासंस्थितां हिरण्यप्राणामात्राजलन्ते कृत्तां दर्पयन्ते पद्मे स्थितां पद्मवर्णां श्री ह्रीं ऐं ओं सर्वमङ्गलाय स्वाहा ओम ऐं ह्रीं श्रीं प्रभासां विलसतां विलन्ते श्रियं लोहे देवजुष्टां विहारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीं श्री ह्रीं ऐं ओं सर्वभद्रियै स्वाहा ओम ऐं ह्रीं श्रीं वैद्यमान् देवसखकीर्तिञ्चमणिना सह प्रादुर्भूतस्य राष्ट्रेऽस्मि कीर्तिमृत्युं ददातु मे श्री ह्रीं ऐं ओं सर्वभद्रिये स्वाहा ओम ऐं ह्रीं श्रीं शुद्धिवासामलां ज्येष्ठां लक्ष्मीं श्री ह्रीं ऐं ओं सनातन्ये स्वाहा ओम ऐं ह्रीं श्रीं छन्दद्वारां दुरादर्शां श्री ह्रीं ऐं ओं सर्वानवद्याय स्वाहा ओम ऐं ह्रीं श्रीं मनसक्कामारुषिपादसत्यमतीमहे वसूनां रूपमन्नस्य महेश्वरीं श्री ह्रीं ऐं ओं सर्वाङ्गसुन्दर्ये स्वाहा ओम ऐं ह्रीं श्रीं कर्तमेन प्रजाभूतामयि सम्भवहस्तमः श्रियं वासे मे कुले मातरः श्री ह्रीं ऐं ओं सर्वसाक्षिण्ये स्वाहा ओम ऐं ह्रीं श्रीं आवसृजन्तु सिद्धानि सिद्धीनवसमे कृपेण जयेम मातरस्य श्रियं श्री ह्रीं ऐं ओं सर्वात्मिकाय स्वाहा ओम ऐं ह्रीं श्रीं मात्रां पुष्करणीं पुष्टिपुष्वर्धां हेममालिनीं सूर्यां श्री ह्रीं ऐं ओं सर्वसौख्यदात्र्यै स्वाहा ओम ऐं ह्रीं श्रीं मात्रां विस्तरणीं व्यक्तिपुष्करां पद्मालिनीं चन्द्रां हिरण्मयी लक्ष्मीं श्री ह्रीं ऐं ओं सर्वविमोहिन्ये स्वाहा ओम ऐं ह्रीं श्रीं जातवेदो लक्ष्मी मनवहामिनी यस्यां हिरण्यं प्रभुदङ्गाभो दास्यो स्वाहान् विद्ये श्री ह्रीं ऐं ओं सर्व आधाराय स्वाहा ओम ऐं ह्रीं श्रीं हिरण्यवर्णां हरिणीं स्वर्णरजतस्वरूपां चन्द्रां हिरण्मयी लक्ष्मीं श्री ह्रीं ऐं ओं सर्वगताय स्वाहा ओम ऐं ह्रीं श्रीं जातवेदो लक्ष्मी मनवहामिनी यस्यां हिरण्यं विद्ये कामस्वं श्री ह्रीं ऐं ओं सर्वाभरणवर्जिताय स्वाहा ओम ऐं ह्रीं श्रीं स्वरूपानन्दमत्यां तस्यनाथप्रबोधिनीं श्रियं देवपक्वे श्री ह्रीं ऐं ओं सर्वारुणाय स्वाहा ओम ऐं ह्रीं श्रीं महांसोस्मितां हिरण्यप्राहारामात्राञ्जलन्ते नृत्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां श्री ह्रीं ऐं ओं सर्वमात्रे स्वाहा ओम ऐं ह्रीं श्रीं चन्द्रां प्रभासां यशसां जलन्ते श्रियं लोके देवजुष्टां उदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां श्री ह्रीं ऐं ओं सर्वभूषणभूषितायै स्वाहा ओम ऐं ह्रीं श्रीं सांगायै सायिदायै सशक्ति सपरिवारायै ध्यायेयी लक्ष्मीं धूमावत्यै विद्महे गासगरलीं संहारणे धीमहि तन्नो धूमा प्रचोदयात् श्री ह्रीं ऐं ओं धूमावत्यै विहाय पूर्णायै
प्रियताम ओम ऐं ह्रीं श्रीं बहलां क्यासनाय नमः ओम बहलां क्लीं नमः ओम बहलां क्लीं नमः ओम ऐं ह्रीं श्रीं ह्रीं बहलां क्लीं विद्महे सहस्रीं स्तम्भुन्य धीमहि ह्रीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं ह्रीं श्रीं बहलां क्लीं विद्महे सहस्रीं स्तम्भुन्य धीमहि तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं ह्रीं श्रीं ह्रीं बहलां क्लीं विद्महे सहस्रीं स्तम्भुन्य धीमहि सहस्रीं तन्नो देवी प्रचोदयात् श्रीं ह्रीं बहलां क्लीं स्वाहा ओम ऐं ह्रीं श्रीं आदित्यवर्णे तपसोति जातो वनस्पति स्तवृक्षोदविद्वः श्रीं ह्रीं ऐं ॐ गहारार्ताय स्वाहा ओम ऐं ह्रीं श्रीं वैद्यमान् देवसः कीर्तिश्च मणिनाथः श्रीं ह्रीं ऐं ॐ कालहन्त्रिये स्वाहा ओम ऐं ह्रीं श्रीं लक्ष्मीर्नाशयाम्यहम् श्रीं ह्रीं ऐं ॐ कामेश्ये स्वाहा ओम ऐं ह्रीं श्रीं नित्यपुष्टाम् श्रीं ह्रीं ऐं ॐ कामिदार्थाय स्वाहा ओम ऐं ह्रीं श्रीं वसूनां रूपमन्नस्य महेश्वरीं श्रीं ह्रीं ऐं ॐ कामसञ्जीवन्ये स्वाहा ओम ऐं ह्रीं श्रीं तन्मेन प्रजाभूतामयि सम्भवहर्तमा श्रीं ह्रीं ऐं ॐ कल्याये स्वाहा ओम ऐं ह्रीं श्रीं महावसुजन्तचित्तानि चिक्कीतोषमे गृहेण च देवीं मातरग्रश्रियम् श्रीं ह्रीं ऐं ॐ कठिनस्थनमण्डलाय स्वाहा ओम ऐं ह्रीं श्रीं मात्रा पुष्करणीं पुष्टिं स्वर्णाहां निर्मालिनीं सूर्यां हिरण्मयीं लक्ष्मीं श्रीं ह्रीं ऐं ॐ श्रीं ह्रीं ऐं ॐ करभौरवे स्वाहा ओम ऐं ह्रीं श्रीं मात्रा पुष्करणीं यत्तिं पिङ्गलाहां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं श्रीं ह्रीं ऐं ॐ कलानादमुख्ये स्वाहा ओम ऐं ह्रीं श्रीं कामावेदो लक्ष्मीमलवहामीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वाहा श्रीं ह्रीं ऐं ॐ खजकजदाम्बुजाय स्वाहा ओम ऐं ह्रीं श्रीं हिरण्यवर्णां हरणीं सुवर्णचतुस्रां चन्द्रां हिरण्मयीं लक्ष्मीं श्रीं ह्रीं ऐं ॐ कटाक्षसन्धिकरुणाय स्वाहा ओम ऐं ह्रीं श्रीं कामावगजातवेदो लक्ष्मीमलवहामीं यस्यां हिरण्यं विद्ये गावस्वं श्रीं ह्रीं ऐं कवालीं प्राणनायिकाय स्वाहा ओम ऐं ह्रीं श्रीं कामसोस्मितां हिरण्यप्राहारमात्रा श्रीं ह्रीं अश्वपूरारदमध्यां दस्तिनादप्रबोधिनीं श्रियन्ते उपक्वे श्रीमादेवी श्रीं ह्रीं ऐं ॐ कारुण्यविग्रहाय स्वाहा ओम ऐं ह्रीं श्रीं पद्मान्ते पद्मे सिदा पद्मवर्णां त्वामिगोपक्वे श्रियं श्रीं ह्रीं ऐं ॐ कान्तायै स्वाहा ओम ऐं ह्रीं श्रीं चन्द्रां प्रभासां सुतां ज्वलन्तीं श्रियं लोहे देवजुष्टां उदारां तां पत्नीमीं शरणमहं प्रपद्ये लक्ष्मीं श्रीं ह्रीं ऐं ॐ कान्तिं दूर्भावल्ये स्वाहा ओम ऐं ह्रीं श्रीं आदित्यवर्णे तमसोति जातो वनस्पतिस्तव वृक्षोदविद्वः तस्य फलार्थवसानतन्तुमायान्तरायास्य भाग्या श्रीं ह्रीं ऐं ॐ कलालाभाय स्वाहा ओम ऐं ह्रीं श्रीं वैद्यमान् देवसः कीर्तिश्च मणिनाथः प्रातर्भूतोऽस्य राष्ट्रेऽस्मिन् कीर्तिमृत्युं श्रीं ह्रीं ऐं कम्बुखण्डिये स्वाहा ओम ऐं ह्रीं श्रीं पुष्टिभासामराञ्ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृत्युञ्च सर्वान् श्रीं ह्रीं ऐं ॐ खरनिश्चितवल्लभाय स्वाहा ओम ऐं ह्रीं श्रीं तत्त्वारान्तरादर्शां नित्यपुष्टाङ्गरीहिणीः ईश्वरीकं सर्वभूतानां स्वामिलो श्रीं ह्रीं ऐं ॐ सर्ववल्लिसमभुजाय स्वाहा ओम ऐं ह्रीं श्रीं मनसक्काममाहूतिं वाचस्पत्यमसीमहे वसूनां रूपमन्नस्य महेश्वरी श्रेयदा श्रीं ह्रीं ऐं कस्तूरितिलहाञ्जितायै स्वाहा शान्तायै सायुधायै सतत्तिसौर्वायिकायै लक्ष्मीं बहलां श्रीविद्महे घनसर्गगरीं सम्पुण्यधीमहि सरस्वतीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं ह्रीं श्रीं बहलां श्रीम्बिकायै पूर्णायै वौषधे ओम ऐं ह्रीं श्रीं बहलां नमः धूमाश्रादयामि ओम ऐं ह्रीं श्रीं बहलां नमः दीपं दर्शयामि ओम ऐं ह्रीं श्रीं बहलां नमः निवेदयामि ओम ऐं ह्रीं श्रीं बहलां नमः आचमनीयं समर्पयामि ओम ऐं ह्रीं श्रीं बहलां नमः आचमनीयं ओम ऐं ह्रीं श्रीं बहलां अम्बिकायै नमः दीपं दर्शयामि ओम ऐं ह्रीं श्रीं बहलां अम्बिका देवी प्रीयतामग्निमध्येनन्दाय नमः धर्माय नमः ओम
राजमादङ्ग्यासनाय नमः ओम ऐं ह्रीं श्रीं राजमादङ्गीमूर्तये नमः ओम राजमादङ्ग्ये नमः ओम ऐं सुगप्रियाय विद्महे क्लीं गामिषीमहि तन्नः श्यामा प्रचोदयात् स्वाहा ओम ऐं सुगप्रियाय विद्महे क्लीं गामिषीमहि तन्नः श्यामा प्रचोदयात् स्वाहा ओम ऐं सुगप्रियाय विद्महे क्लीं गामिषीमहि तन्नः श्यामा प्रचोदयात् स्वाहा ओम ऐं ह्रीं श्रीं सप्तमे प्रजा भूतामयि सम्भवहर्तमा श्रियम्बासे मे कुले मातरं पद्ममालिनी श्रीं क्लीं ऐं ओं गहारार्ताय स्वाहा ओम ऐं ह्रीं श्रियम्बासे मे कुले श्रीं क्लीं ऐं ओं हंसगद्ये स्वाहा ओम ऐं ह्रीं श्रीं मात्रां पुष्करणीं श्रीं स्वर्णाहां निर्मालिनी सूर्यां निर्मयी लक्ष्मीं श्रीं क्लीं ऐं ओं गाढः प्रणोज्वलाय स्वाहा ओम ऐं ह्रीं क्लीं मात्रां पुष्करणीं श्रीं विकलाहां पद्ममालिनी छत्रां निर्मयी लक्ष्मीं श्रीं क्लीं ऐं ओं हारहार भुजापोहाय स्वाहा ओम ऐं ह्रीं श्रीं रामजरावेदो लक्ष्मीर्नवहामिनी यस्यां शरण्यं पुरुषानहं श्रीं क्लीं ऐं गंगाकन्ये स्वाहा ओम ऐं ह्रीं श्रीं शरण्यं स्वामोर्धस्वां मित्रां जन्मयी लक्ष्मीं जातवेदो श्रीं क्लीं ऐं ओं हल्यवर्तिताय स्वाहा ओम ऐं ह्रीं श्रीं जातवेदो लक्ष्मीर्नवहामिनी यस्यां शरण्यं विद्ये कामस्वं श्रीं क्लीं ऐं हरिपति समाराध्याय स्वाहा ओम ऐं ह्रीं श्रीं सर्वपुराणतमध्यां दक्षिणाप्रबोधिनीं श्रियन्ते उपक्वे श्रीमाते श्रीं क्लीं ऐं ओं हठात्कारकदासुराय स्वाहा ओम ऐं ह्रीं श्रीं धां संस्कृतां निर्णेत्राहारामात्राञ्जलन्तीं नृत्तां तर्पयन्ति पद्मे सितां पद्मवर्णां श्रीं क्लीं ऐं हर्षप्रदाय स्वाहा ओम ऐं ह्रीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं प्रियं लोहे देवजुष्टां दारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर् श्रीं क्लीं ऐं ओं हरिगोत्रिये स्वाहा ओम ऐं ह्रीं श्रीं आदित्यवर्णे तपसोदजातो वनस्पतिस्थं वृक्षोदविल्पाहारस्य बलान्तपसानसन्तु मायान्तरायास्तभाग्या श्रीं क्लीं ऐं ओं हर्तसन्तमहापकाय स्वाहा ओम ऐं ह्रीं श्रीं उपैतुमान् देवसखकीर्तिमणिनाथः प्रातर्भूतोऽस्मि रात्रेऽस्मिन् श्रीं क्लीं ऐं हल्लीकालाससन्दुष्टाय स्वाहा ओम ऐं ह्रीं श्रीं ज्योतिवासामलाञ्जेष्ठामलक्ष्मीर्नाशयाम्यहम् श्रीं क्लीं ऐं ओं हंसमन्त्रातरूपिणी स्वाहा ओम ऐं ह्रीं श्रीं चन्द्रद्वारान्तरादर्शानित्यवृत्तां श्रीं क्लीं ऐं ओं हानोपानन्मुक्ताय स्वाहा ओम ऐं ह्रीं श्रीं सत्यमसीमहे वसूनां रूपमन्नर्जमये श्री श्रीयदाभ्यसाः श्रीं क्लीं ऐं ओं कर्षिण्ये स्वाहा ओम ऐं ह्रीं श्रीं श्रियम्बासे मे मातरं पद्मालिनीं श्रीं क्लीं ऐं हारी सोदर्ये स्वाहा ओम ऐं ह्रीं श्रीं महावसुचन्द्रचित्तानि श्रीं क्लीं ऐं ओं गाः गूगुमुखस्तुत्याय स्वाहा ओम ऐं ह्रीं श्रीं मातरां पुष्करणीं पुष्टिं स्वर्णाहां निर्वाणिनीं सूर्यां श्रीं क्लीं ऐं ओं हानिविवर्जिताय स्वाहा ओम ऐं ह्रीं श्रीं मातरां पुष्करणीं यष्टिं पिङ्गलाहां पद्ममालिनीं चन्द्रां जन्मयी लक्ष्मीं जातः श्रीं क्लीं ऐं ओं हाय्यङ्कविनकृतयाय स्वाहा ओम ऐं ह्रीं श्रीं रामावतिराधवेदो लक्ष्मीमनमहामिनीः यस्यां हिरण्यं विन्देऽङ्गामस्वं पुरुषारय अन्य पिते कामस्व पुरुषानहं श्रीं क्लीं ऐं ओं हरिगोपारुणां सुखायै स्वाहा सांगायै सायितायै सशक्ति क्लीं कामेश्वरी ओम ऐं ह्रीं सुगप्रियाय विद्महे क्लीं कामेश्वरी सौभुदण्डस्यामा प्रचोदयात् सकलग्रीं राजमातङ्गीर्विकायै पूर्णायै ओषधी ओम ऐं ह्रीं श्रीं राजमातङ्गी देव्यै नमः धूममाग्रापयामि ओम ऐं ह्रीं श्रीं राजमातङ्गी देव्यै नमः दीपं दर्शयामि राजमातङ्गी नमः निवेदयामि ओम राजमातङ्गी नमः नीराञ्जनं दर्शयामि अनेन दिव्यमङ्गल होमेन भगवति राजमातङ्ग्यं विना प्रीयताम् ओम ऐं ह्रीं श्रीं राजमातङ्ग्यम्बिका प्रीतमों कमलात्मिकासनां कमलात्मिकामूर्तये नमः ओम ऐं ह्रीं श्रीं कैलक्लीं महादेवी च विद्महे सकलग्रीं विष्णुपत्नी धीमहि सकलग्रीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं ह्रीं श्रीं कैलक्लीं महादेवी च विद्महे सकलग्रीं विष्णुपत्नी धीमहि सकलग्रीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं ह्रीं श्रीं कैलक्लीं देवी च
विद्महे सहस्रने विष्णुपत्नी सकल तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीं हिरण्यवर्णां हरिणीं सुवर्णोदन्द्रां हिरण्मयी लक्ष्मीं जातवेदो मावह श्रीं क्लीं ऐं ओं लहाराज्ञाय स्वाहा ओम ऐं क्लीं श्रीं दामावह जातवेदो श्रीं क्लीं ऐं ओं लतापूज्याय स्वाहा ओम ऐं क्लीं श्रीं सर्वभूतात्मत्यां तस्याद प्रबोधयेन प्रियन्ते विमोक्षे श्रीमादेवी सुदां श्रीं क्लीं ऐं ओं लयविद्वेश्वर्ये स्वाहा ओम ऐं क्लीं श्रीं श्रीं क्लीं ऐं ओम लास्य दर्शन संतुष्टाय स्वाहा ओम ऐं क्लीं श्रीं लक्ष्मीर्मेण सदां त्वां ऋणे श्रीं क्लीं ऐं लाभालावर्जिताय स्वाहा ओम ऐं क्लीं श्रीं आदित्यवर्णे तपसोजालो वनस्पतिस्तव वृक्षोदविद्वाः श्रीं क्लीं ऐं ओम लभ्येतरण्याय स्वाहा ओम ऐं क्लीं श्रीं वैद्वां देवसगकीर्तिश्चमयनाथः प्रातर्भूतोऽस्मिन् तदात्मे श्रीं क्लीं ऐं ओम लावण्यशालिन्ये स्वाहा ओम ऐं क्लीं श्रीं लक्ष्मीर्नामयाम्यहम् श्रीं क्लीं ऐं लघुसिद्धिदाय स्वाहा ओम ऐं क्लीं श्रीं दत्त्वाराङ्गदादृशानित्यवृत्ताङ्गरेशिनीः ईश्वरीं सर्वभूतानां श्रीं क्लीं ऐं ओम लाक्षासवर्णभाय स्वाहा ओम ऐं क्लीं श्रीं वाससत्कामाभूतिवाससत्यमधीमहि बहूनां रूपमन्नस्य मयि श्रीं क्लीं ऐं ओम लक्ष्मणाकृतपूजिताय स्वाहा ओम ऐं क्लीं श्रीं कष्टमेन प्रजाभूतामयि सम्भवहत्तमा श्रियं वासे मे कुले मातरम् श्रीं क्लीं ऐं ओम लभ्यधराय स्वाहा ओम ऐं क्लीं श्रीं मासुदन्तचित्तानि सिद्धीर्वस्मे गृहेण च देवीं मातरग् श्रियं श्रीं क्लीं ऐं ओम लब्धभक्तिवल्लभाय स्वाहा ओम ऐं क्लीं श्रीं मातरां पुष्करिणीं पुष्टिं स्वर्णाः निर्मालिनीं सूर्यां हिरण्मयी लक्ष्मीं श्रीं क्लीं ऐं ओम लाङ्गलायुधाय स्वाहा ओम ऐं क्लीं श्रीं मातरां पुष्करिणीं यत्रीं पिङ्गलाः पद्मालिनीं चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्लीं ऐं ओम लग्नचामरकस्थ श्री शारदा परिवीजिताय स्वाहा ओम ऐं क्लीं श्रीं तामावहजातवेदो लक्ष्मीं परमहामिनीः यस्यां हिरण्यं देवपुरुषानहं श्रीं क्लीं ऐं ओम लज्जावरसमाराध्याय स्वाहा ओम ऐं क्लीं श्रीं हिरण्यवर्णां हरिणीं सुवर्णस्वस्नां चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्लीं ऐं ओम लम्बडाय स्वाहा ओम ऐं क्लीं श्रीं तामावहजातवेदो लक्ष्मीं परमहामिनीः यस्यां हिरण्यं विद्येङ्गामस्वं श्रीं क्लीं ऐं ओम लकुलेश्वर्ये स्वाहा ओम ऐं क्लीं श्रीं अश्वपूर्वाप्रतपत्यां तस्यनाथप्रबोधिनीं श्रियन्ते विपक्वे श्रीमा श्रीं क्लीं ऐं ओम लब्धमानाय स्वाहा ओम ऐं क्लीं श्रीं महासौमितां हिरण्यप्राहारामात्राञ्जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां श्रीं क्लीं ऐं ओम लब्धरसाय स्वाहा ओम ऐं क्लीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोहे देवजुष्टां तारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्त्वां ऋणे श्रीं क्लीं ऐं ओम लब्धसन्मृत्यै स्वाहा ओम ऐं क्लीं श्रीं गायै लह्री महादेवी विद्महे सकलह्रीं विष्णुपत्नी धीमहि सकलह्रीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीं महालक्ष्मी अम्बिकायै कमलात्मिका देवी नमः धूपमान् ग्रापयामि ओम ऐं क्लीं श्रीं कमलात्मिका देवी नमः दीपं दर्शयामि ओम ऐं क्लीं श्रीं कमलात्मिका देवी नमः निवेदयामि ओम कमलात्मिका देवी नमः नीलरञ्जनं दर्शयामि अनेन दिव्यमङ्गलहोमेन भगवति कमलाक्षम्बिका देवी नमः ओम अनन्ताय नमः धर्माय नमः दुर्गादेव्याय नमः दुर्गादेवीमूर्तये नमः ओम ऐं क्लीं श्रीङ्गायै लीलाग्रीङ्गात्याय विद्महे कलरीं कन्याकुमारीधीमहि सकलतन्नो प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीङ्गायै लीलाग्रीङ्गात्याय विद्महे कलरीं कन्याकुमारीधीमहि सकलतन्नो प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीङ्गायै लीलाग्रीङ्गात्याय विद्महे कलरीं कन्याकुमारीधीमहि सकलतन्नो देवी प्रचोदयात् स्वाहा ओम ऐं क्लीं श्रीमादित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोदविद्वाः तस्य बलान्तरसानन्दमायान्तरायात् सवाक्यात् श्रीं क्लीं ऐं ओम क्लीङ्गारण्ये स्वाहा ओम ऐं क्लीं श्रीं वैष्णवकीर्तिश्चमयनाथः श्रीं क्लीं ऐं ओम क्लीङ्गारतये स्वाहा ओम ऐं क्लीं श्रीं शुद्धिवासाङ्गान्येष्टामलक्ष्मीर्नाथयाम्यहम् श्रीं क्लीं ऐं ओम क्लीं मध्याय स्वाहा ओम ऐं क्लीं श्रीं गन्धद्वाराङ्गदादृशानित्यपुष्टाङ्गरेशिनीः ईश्वरीं सर्वभूतानां स्वामिको
श्रीं क्रीं ऐं ओं क्रीं चिकामणये स्वाहा ओम ऐं क्रीं श्रीं मनस्कामाहूतिं वाचसत्यमसीमहे वसूनां रूपमन्यस्मै श्रीं श्रीं क्रीं ऐं ओं क्रीङ्गारकुण्डाग्निदिकाय स्वाहा ओम ऐं क्रीं श्रीं कर्तवेन प्रजाभूतामयि सम्भवहर्तमाश्रियं वाचे मे कुले मातरम् श्रीं क्रीं ऐं क्रीङ्गारचन्द्रिकाय स्वाहा ओम ऐं क्रीं श्रीं महावसुचन्द्रचिक्कानि चिक्कीदोषमे कृतेर्देवी मातरकश्रियं श्रीं क्रीं ऐं क्रीङ्गारवात्सुज्ये स्वाहा ओम ऐं क्रीं श्रीं मात्रा पुष्करणीं पुष्टिं स्वर्णाहां ब्रह्माणिनीं सूर्यां श्रीं क्रीं ऐं क्रीङ्गारां भोजसञ्जलाय स्वाहा ओम ऐं क्रीं श्रीं मात्रा पुष्करणीं चिक्कीकराहां पद्मानिनीं श्रीं क्रीं ऐं क्रीङ्गारगन्धाङ्गुलिकाय स्वाहा ओम ऐं क्रीं श्रीं तामावजातवेदो लक्ष्मीर्वहामीं यस्यां हिरण्यं प्रभूदङ्गावो विदेह पुरुषानहं श्रीं क्रीं ऐं क्रीङ्गारेकपरायणाय स्वाहा ओम ऐं क्रीं श्रीं हिरण्यवर्णां हिरण्यं सुवर्णसरस्वतां चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं ओम क्रीङ्गारदीर्घिका हंसिये स्वाहा ओम ऐं क्रीं श्रीं तामावजातवेदो लक्ष्मीर्वहामीं यस्यां हिरण्यं श्रीं क्रीं ऐं ओं क्रीङ्गारोद्यानकेकन्ये स्वाहा ओम ऐं क्रीं श्रीं स्वसूर्वानसमद्यां कस्तिनाथप्रबोधिनीं श्रियन्ते वक्वे श्रीमादेवीर्जुषतां श्रीं क्रीं ऐं ओं क्रीङ्गारण्यहरण्ये स्वाहा ओम ऐं क्रीं श्रीं महांसोद्धितां हिरण्यप्राहारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं श्रीं क्रीं ऐं ओं क्रीङ्गारमालवर्ये स्वाहा ओम ऐं क्रीं श्रीं सदां प्रभातां ज्वलन्तीं श्रियं लोहे देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर् श्रीं क्रीं ऐं क्रीङ्गारपञ्चदुर्गे स्वाहा ओम ऐं क्रीं श्रीं आदित्यवर्णे तपसोदिजातो वनस्पतिस्थव वृक्षोदविद्वाहास्य बलान्तपसान्तमायान्तराया सभाख्या लक्ष्मीः श्रीं क्रीं ऐं ओं क्रीङ्गाराङ्गणदीपिकाय स्वाहा ओम ऐं क्रीं श्रीं प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमन्त्रं ददातु मे श्रीं क्रीं ऐं ओं क्रीङ्गारहन्तरासिंहे स्वाहा ओम ऐं क्रीं श्रीं शुद्धिवासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् श्रीं क्रीं ऐं ओं क्रीङ्गाराम्भोजभृङ्गिकाय स्वाहा ओम ऐं क्रीं श्रीं चन्द्रद्वारां नित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां स्वामिको श्रीं क्रीं ऐं ओं क्रीङ्गारस्मनोमात्ये स्वाहा ओम ऐं क्रीं श्रीं मनसक्कामाहूतिं वाचसत्यमसीमहे वसूनां रूपमन्यस्य मयि श्रेयदा श्रीं क्रीं ऐं क्रीङ्गारस्मनोमात्ये स्वाहा क्रीङ्गारधर्मञ्जर्ये स्वाहा ओम ऐं क्रीं श्रीं कायै लक्ष्मीं कात्यायनाय विद्महे कवसगरीं कन्याकुमारीधीमहि सकलग्रीं तन्नो दुर्गी प्रचोदयात् स्वाहा ओम ऐं क्रीं श्रीं समस्तदेवी दुर्गादेवी विद्महे पूर्णायै वषड् ओम ऐं क्रीं श्रीं दुर्गादेवी नमः दूर्वांश्रावयामि ओम ऐं क्रीं श्रीं दुर्गादेवी नमः दीपं दर्शयामि ओम ऐं क्रीं श्रीं दुर्गायै नमः निवेदयामि ओम ऐं क्रीं श्रीं दुर्गादेवी नमः ओम ऐं क्रीं श्रीं महा पानेन दिव्यमङ्गल होमेन दुर्गादेवी प्रियदां ओम महालक्ष्म्यासनां महालक्ष्मीमूर्तये नमः ओम महाकैलगे महादेवी विद्महे गाताग्रीं विष्णुपत्नीदेवी तन्नो लक्ष्मी प्रचोदयात् स्वाहा ओम ऐं क्रीं श्रीं गायै लक्ष्मी महालक्ष्मी विद्महे ग्रीं विष्णुपत्नीदेवी सकलग्रीं तन्नो देवी प्रचोदयात् स्वाहा ओम ऐं क्रीं श्रीं महालक्ष्मी विद्महे सकलग्रीं विष्णुपत्नी सकलग्रीं तन्नो लक्ष्मी प्रचोदयात् श्रीं क्रीं ऐं ओं महालक्ष्मी स्वाहा ओम ऐं क्रीं श्रीं कर्तव्यं प्रजाभूता श्रीं क्रीं ऐं ओं सखाराज्ञाय स्वाहा ओम ऐं क्रीं श्रीं देवी मातरं वाचे मे कुले श्रीं क्रीं ऐं ओं समरसाय स्वाहा ओम ऐं क्रीं श्रीं सूर्यामण्डलमयी लक्ष्मीं जातवेदो नावः श्रीं क्रीं ऐं ओं सकलागमसंस्थिताय स्वाहा ओम ऐं क्रीं श्रीं क्रीं ऐं ओं सर्ववेदान्ततात्पर्य भूमिये स्वाहा ओम ऐं क्रीं श्रीं जातवेदो लक्ष्मीर्वहामीं यस्यां हिरण्यं प्रभूदङ्गावो धास्यो स्वाहा श्रीं क्रीं ऐं ओं सतसदाश्रियाय स्वाहा ओम ऐं क्रीं श्रीं हिरण्यवर्णां हिरण्यं सुवर्णरजस्वतां चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं ओं सकलाय स्वाहा ओम ऐं क्रीं श्रीं तामावजातवेदो लक्ष्मीर्वहामीं यस्यां हिरण्यं विद्येयं
कामस्वं श्रीं क्रीं ऐं ॐ सदा सदा श्रियाय स्वाहा ॐ ऐं क्रीं क्रीं कन्यवर्णां हिरण्यं सुवर्णतन्द्रां हिरण्मयी लक्ष्मीं जातवेदो श्रीं क्रीं ऐं ॐ सकलाय स्वाहा ॐ ऐं क्रीं क्रीं कामाय जातवेदो लक्ष्मी नरमहामिनीं यस्यां हिरण्यं विद्ये कामस्वं श्रीं क्रीं ऐं ॐ साध्याय स्वाहा ॐ ऐं क्रीं क्रीं कामस्वं जलन्ति नृत्ता तर्पयन्ति पद्मे सिता पद्मवर्णात्वामिगवक्वे श्रियं श्रीं क्रीं ऐं सत्करितायिनी स्वाहा ॐ ऐं क्रीं क्रीं चन्द्रा प्रभासां जलन्तीं श्रियं लोहे देवदृष्टामुदारां दापत्नीवीं शरणमहं प्रपद्य लक्ष्मीर्मेण सदां त्वावृणे श्रीं क्रीं ऐं घनहादमृद्याय स्वाहा ॐ ऐं क्रीं क्रीं आदित्यवर्णे रसोति जातो वनस्पतिस्थलवृक्षो विद्वः तस्य वरान्तपदानन्दमायाश्च वाक्या लक्ष्मी श्रीं क्रीं ऐं ॐ सदा सुरभिन्नी स्वाहा ॐ ऐं क्रीं क्रीं वैद्यमान् देवसहकीर्तिश्च मणिनाथः पादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृत्तिं ददातु मे श्रीं क्रीं ऐं ॐ सकलाधिष्ठानरूपाय स्वाहा ॐ ऐं क्रीं क्रीं लक्ष्मीर्नाशयाम्यहमभूतिमसमृद्धर्वान्नतमे कृतात् श्रीं क्रीं ऐं ॐ सद्यरूपाय स्वाहा ॐ ऐं क्रीं क्रीं गन्धद्वारान्तरादर्शानित्यवृत्ताङ्गरीषिणीः ईश्वरीं सर्वभूतानां श्रीं क्रीं ऐं ॐ समावृत्ये स्वाहा ॐ ऐं क्रीं क्रीं मनसक्राममाभूतिं वाचसत्यमसीमहे श्रीं क्रीं ऐं ॐ सर्वप्रपञ्चनिर्मात्र्ये स्वाहा ॐ ऐं क्रीं क्रीं कर्तमेन प्रजाभूतामयि सम्भवहर्तमाश्रयं वासे मे कुले मातरम् श्रीं क्रीं ऐं ॐ समानादिकवर्जिताय स्वाहा ॐ ऐं क्रीं क्रीं आवसृजन्तसिद्धानि सिद्धीतवसमे गृहे च देवी मातरग्रश्रियं श्रीं क्रीं ऐं ॐ सर्वोत्तुङ्गाय स्वाहा ॐ ऐं क्रीं क्रीं मात्रां पुष्करणीं पुष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं ॐ शङ्खकीनाय स्वाहा ॐ ऐं क्रीं क्रीं मात्रां पुष्करणीं यष्टिं शिखरां पद्मालिनीं चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं ॐ सगुणाय स्वाहा ॐ ऐं क्रीं क्रीं ताम्बावगजातवेदो लक्ष्मीं वरप्रहामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषानहं श्रीं क्रीं ऐं ॐ सकल इष्टदायै स्वाहा ॐ ऐं क्रीं क्रीं गायै क्रीं महालक्ष्मी च विद्महे सकलह्रीं धीमहि सकलह्रीं तन्नो लक्ष्मी प्रचोदयात् स्वाहा ॐ ऐं क्रीं श्री महालक्ष्मीं विदायै पूर्णायै औषधो ॐ ऐं क्रीं श्री महालक्ष्मीं विदायै नमः धूमान्त्रापयामि ॐ महालक्ष्मीं विदायै नमो नमः धूमान्त्रापयामि ॐ महालक्ष्मीं विदायै नमः दीपं दर्शयामि ॐ ऐं क्रीं श्री महालक्ष्मी नमः निवेदयामि ॐ ऐं क्रीं श्री महालक्ष्मी नमः नीराञ्जनदीपं दर्शयामि अनेन दिव्यमङ्गलहोमेन भगवती महालक्ष्मी प्रीयदामो सरस्वत्यासनाय नमः ॐ सरस्वतीमूर्तये नमः ॐ ऐं क्रीं क्रीं गायै लक्ष्मीं वीणापानाय विद्महे सकलह्रीं विरिञ्चपत्नी धीमहि सकलह्रीं तन्नो देवी प्रचोदयात् स्वाहा ॐ ऐं क्रीं श्रीं गायै लह्रीं वीणापानाय विद्महे सकलह्रीं सा विरिञ्चपत्नी धीमहि तन्नो वाणी प्रचोदयात् स्वाहा ॐ ऐं क्रीं श्रीं गायै लक्ष्मीं वीणापानाय विद्महे सकलह्रीं विरिञ्चपत्नी धीमहि सकलह्रीं तन्नो वाणी प्रचोदयात् श्रीं क्रीं ऐं ॐ सरस्वत्यै स्वाहा ॐ ऐं क्रीं श्रीं हिरण्यवर्णां हरिणीं श्रीं क्रीं ऐं ॐ गहारण्ये स्वाहा ॐ ऐं क्रीं श्रीं कामावजातवेदो लक्ष्मीं वरप्रहामिनीं यस्यां हिरण्यं विद्येयं कामस्वं श्रीं क्रीं ऐं ॐ काव्यलोलाय स्वाहा ॐ ऐं क्रीं श्रीमस्वरूपानतमध्यां कस्तिनाथप्रबोधिनीं श्रियं देवीं वक्वे श्रीमादेवी श्रीं क्रीं ऐं ॐ कामेश्वरमनोहराय स्वाहा ॐ ऐं क्रीं श्रीं कामसोत्थितां हिरण्यप्राकारामात्रां ज्वलन्तीं दृष्टां तर्पयन्ति पद्मे स्थितां श्रीं क्रीं ऐं ॐ कामेश्वरप्राणाढ्ये स्वाहा ॐ ऐं क्रीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोहे पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य दां त्वां वृणे श्रीं क्रीं ऐं ॐ कामेश्वरङ्गवासिन्ये स्वाहा ॐ ऐं क्रीं श्रीं आदित्यवर्णे भाग्या लक्ष्मीः श्रीं क्रीं ऐं ॐ कामेश्वरालिङ्गाङ्गी स्वाहा ॐ ऐं क्रीं श्रीं वैद्यमान् देवसहकीर्तिश्च मणिनाथः श्रीं क्रीं ऐं ॐ कामेशुखप्रदाय स्वाहा ॐ ऐं क्रीं श्रीं स्तुत्यासामनाञ्जयतामलक्ष्मीर्
श्रीं क्रीं ऐं ओं कामेश्वर प्रणयिन्ये स्वाहा ओम ऐं क्रीं श्रीं चन्द्रद्वारान्तरादर्शानित्यपुष्टाङ्गरेशिनी शरीरं सर्वभूतानां स्वामिनो श्रीं क्रीं ऐं ओं कामेश्वर विलासिन्ये स्वाहा ओम ऐं क्रीं श्रीं मनसक्काममाभूतिं वाचसत्यमतीमहे बहूनां श्रीं क्रीं ऐं ओं कामेशवसिद्ध्ये स्वाहा ओम ऐं क्रीं श्रीं श्रियंबासे मे कुले मातरं पद्ममालिनीं श्रीं क्रीं ऐं ओं कामेशरमणप्रियाय स्वाहा ओम ऐं क्रीं श्रीं सिद्धिर्वस्मै विहेन च देवी मातरं श्रियंबासे मे कुले श्रीं क्रीं ऐं कामेशरप्रन्नादाय स्वाहा ओम ऐं क्रीं श्रीं मात्रा पुष्करणीं पुष्टिं श्रीं क्रीं ऐं ओं कामेशविमोहिन्ये स्वाहा ओम ऐं क्रीं श्रीं मात्रा पुष्करणीं यस्मिन् पद्ममालिनीं चन्द्रां कृष्णमयी लक्ष्मीं श्रीं क्रीं ऐं ओं कामेश्वर ब्रह्म विद्याय स्वाहा ओम ऐं क्रीं श्रीं तामाभयजातवेदो लक्ष्मीमनवहामिनीः यस्यां हिरण्यं श्रीं क्रीं ऐं ओं कामेश्वर गृहेश्वर्ये स्वाहा ओम ऐं क्रीं श्रीं हिरण्यवर्णां हिरण्यं सुवर्णरत्नसुन्दरां चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं ओं कामेश्वराधर्ये स्वाहा ओम ऐं क्रीं श्रीं तामाभयजातवेदो लक्ष्मीमनवहामिनीः यस्यां हिरण्यं विद्येन कामस्वं श्रीं क्रीं ऐं कामेश्वर महेश्वर्ये स्वाहा ओम ऐं क्रीं श्रीं अश्वपूर्वादमत्यां कशिनादप्रबोधिनीं श्रियन्ते विभक्वे श्रीमादेवी श्रीं क्रीं ऐं ओं कामेश्वर्ये स्वाहा ओम ऐं क्रीं श्रीं भान्तोस्थितां हिरण्यं ब्राह्मणामार्द्रां जलन्ते कृत्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णात्वामिनो श्रीं क्रीं ऐं ओं कामवरनिलयाय स्वाहा ओम ऐं क्रीं श्रीं चन्द्रां प्रभासां यशसां जलन्ते श्रियं लोहे देवजुष्टां उदारां तां मध्यनीं शरणमहं प्रपद्ये लक्ष्मीं श्रीं क्रीं ऐं ओं काञ्जिदार्ताय स्वाहा ओम ऐं क्रीं श्रीं कायै लक्ष्मीं वीणापानाय विद्महे काशहरीं विरिञ्जपत्नी धीमहि तन्नो वासहरीं तन्नो वाणी प्रचोदयात् स्वाहा ओम ऐं क्रीं श्रीं सरस्वती देवी नमः पूर्णां समर्पयामि ओम ऐं क्रीं श्रीं सरस्वती नमः धूपमाग्रापयामि ओम ऐं क्रीं श्रीं सरस्वती देवी नमः दीपं दर्शयामि ओम सरस्वती देवी नमः निवेदयामि ओम सरस्वती देवी नमः नीलाञ्जनदीपं दर्शयामि सरस्वती देवी नमः दिव्यमङ्गल होमेन भगवती सरस्वती प्रीयताम् ओम अनन्तवासुकी दक्षसार्कोलक सन्तबालप्रियपद्ममहापद्म नागराजाय नमः ओम अनन्तवासुकी दक्षसार्कोलक सन्तबालप्रियपद्मनागराजाय स्वाहा ओम ऐं क्रीं श्रीं कायै लक्ष्मीं ह्रीं सकलश्री नागराजाय स्वाहा ओम ऐं क्रीं श्रीं कायै लक्ष्मीं सकलश्रीं सकलश्री नागराजाय स्वाहा ओम ऐं क्रीं श्रीं कायै लक्ष्मीं सकलश्रीं सकलश्री नागराजाय स्वाहा ओम ऐं क्रीं श्रीं आदित्यवर्णेन भाग्यलक्ष्मीः श्रीं क्रीं ऐं ओं लहारण्ये स्वाहा ओम ऐं क्रीं श्रीं उभयदुमान् देवसकीर्तिशमनिनाशः श्रीं क्रीं ऐं ओं लब्धरूपाय स्वाहा लक्ष्मीनाशयाम्यहमभूतिमसमर्च्य सर्वानन्दमे विकार श्रीं क्रीं ऐं ओं लब्धदुते स्वाहा ओम ऐं क्रीं श्रीं चन्द्रद्वारान्तरादर्शानित्यपुष्टाङ्गरेशिनी श्रीं क्रीं ऐं ओं लब्धवाञ्छिताय स्वाहा ओम ऐं क्रीं श्रीं मनसक्काममाभूतिं वाचसत्यमसीमहे वसूनां रूपमन्नस्य मयि श्रीं क्रीं ऐं ओं लब्धमनोदूराय स्वाहा ओम ऐं क्रीं श्रीं कर्तमेन प्रजाभूता श्रीं क्रीं ऐं लब्धसङ्कादुर्गताय स्वाहा ओम ऐं क्रीं श्रीं मानसचन्द्रसिक्तानि सिक्कीर्वसमे गृहे रजदेवी मातरश्रियं श्रीं क्रीं ऐं लब्धसत्ये स्वाहा ओम ऐं क्रीं श्रीं मात्रां पुष्करणीं पुष्टिं स्वर्णाः श्रीं क्रीं ऐं ओं लब्धदेगाय स्वाहा ओम ऐं क्रीं श्रीं मात्रां निष्करणीं यस्यै पिङ्गलाः पद्मालिनीं चन्द्रां हिरण्मयी लक्ष्मीं श्रीं क्रीं ऐं ओं लब्धलीलाय स्वाहा ओम ऐं क्रीं श्रीं तामाभयजातवेदो लक्ष्मीमनवहामिनीः यस्यां हिरण्यं विद्येयपुरुषानहं श्रीं क्रीं ऐं लब्धवृत्त्ये स्वाहा ओम ऐं क्रीं श्रीं हिरण्यवर्णां हिरण्यं स्वर्णरत्नां चन्द्रां हिरण्मयी लक्ष्मी जातवेदो भावः श्रीं क्रीं ऐं ओं
लब्धलीलाय स्वाहा ओम ऐं ह्रीं महाविनेहिं यस्यां हिरण्यं विद्येङ्गामस्वं पुरुषानहं श्रीं ह्रीं ऐं ओं लब्धयौवनशालिन्ये स्वाहा ओम ऐं ह्रीं श्रीमत्सर्वभारतमभ्यां सच्चिदानन्दप्रबोधिनीं श्रीं ह्रीं ऐं ओं लब्धादिसर्वाङ्गसौन्दर्याय स्वाहा ओम ऐं ह्रीं श्रीं महां सौखिदां हिरण्यं प्राहारामार्द्रां ज्वलन्तीं श्रीं ह्रीं ऐं लब्धविभ्रमाय स्वाहा ओम ऐं ह्रीं श्रीं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोहे देवजुष्टां उदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां श्रीं ह्रीं ऐं ओं लब्धराहाय स्वाहा ओम ऐं ह्रीं श्रीमादित्यवर्णे तपसोदिजातो वनस्पतिस्थो वृक्षोदविल्वः तस्य फलान्तपदान्तमायान्तरायास्य भाग्य श्रीं ह्रीं ऐं ओं लब्धभक्त्ये स्वाहा ओम ऐं ह्रीं श्रीं कीर्तिचमणिनाशः प्रादुर्भूतोऽस्य राष्ट्रेऽस्मिन् कीर्तिमृत्यं ददातु श्रीं ह्रीं ऐं ओं लब्धनागमस्तन्ये स्वाहा ओम ऐं ह्रीं श्रीं सुखिवासामलां ज्येष्ठां श्रीं ह्रीं ऐं ओं लब्धभोगाय स्वाहा ओम ऐं ह्रीं श्रीं चन्दद्वारान्तरादर्शानित्यपुष्टां श्रीं ह्रीं ऐं ओं लब्धसुखायै स्वाहा सांगायै सायुधायै सशक्ति सपरिवारायै आनन्दवासुकी दक्षहार्कोडग शङ्खबालकुलिकवक्र महारत्न नागराजाय पूर्णायै वौषधे ओम ऐं ह्रीं श्रीं नागराजाय नमः धूमाग्रापयामि ओम नागराजाय नमः दीपं दर्शयामि अनन्तवासुकी दक्षहार्कोडगप्रदेवं महानागराजे नमः आत्मनीयम् अनन्तवासुकी दक्षहार्कोडगदन्तबालकुलिकवक्र महारत्न नागराजप्रियताम् ओम अग्निमध्ये ओम हैलग्रीं गदाधीं सकलग्रीं नागभूषणम्बिकायै नमः ओम ऐं ह्रीं श्रीं हायैलग्रीं सकलग्रीं सकलग्रीं नागभूषण्ये स्वाहा ओम ऐं ह्रीं श्रीं हायैलग्रीं गदाधीं नागभूषण्ये स्वाहा ओम ऐं ह्रीं हैलग्रीं गदाधीं सकलग्रीं नागभूषण्ये स्वाहा ओम हैलग्रीं गदाधीं सकलग्रीं नागभूषण्ये स्वाहा ओम ऐं ह्रीं हैलग्रीं गदाधीं सकलग्रीं नागभूषण्ये स्वाहा ओम ऐं ह्रीं श्रीं कर्तमेन प्रजाभूतामयी संभवत्तमश्रियं वासे मे कुले श्रीं ह्रीं ऐं ओं ह्रीङ्कारमूर्ते स्वाहा ओम ऐं ह्रीं श्रीं ह्रीं ऐं ओं ह्रीङ्कारसौधशृङ्गकपोदिकाय स्वाहा ओम ऐं ह्रीं श्रीमात्रां स्वर्णाहां लक्ष्मी श्रीं ह्रीं ऐं ओं ह्रीङ्कारदुदामयाय स्वाहा ओम ऐं ह्रीं श्रीमात्रां भगवानिनीं चन्द्रां गङ्गै लक्ष्मीं श्रीं ह्रीं ऐं ओं ह्रीङ्कारकमल इन्द्राय स्वाहा ओम ऐं ह्रीं श्रीं साम्नागराजवेदो लक्ष्मीं सर्वहामिनीं यस्यां हिरण्यं प्रभूतं गावो श्रीं ह्रीं ऐं ओं ह्रीङ्कारभरणगमनये स्वाहा ओम ऐं ह्रीं श्रीं ह्रीं स्वारुणसदां चन्द्रां गङ्गै लक्ष्मीं श्रीं ह्रीं ऐं ओं ह्रीङ्काररसबिम्बिकाय स्वाहा ओम ऐं ह्रीं श्रीं हां सोऽस्मितां हिरण्यप्राहारामार्द्रां ज्वलन्तीं नृत्तां दर्पयन्तीं पद्मेसितां पद्मवर्णां त्वा विभवक्वे श्रियं श्रीं ह्रीं ऐं ह्रीङ्कारघोषिरदाय स्वाहा ओम ऐं ह्रीं श्रीं श्रियं लोहे देवजुष्टां उदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां नृणे श्रीं ह्रीं ऐं ह्रीङ्कारनादनर्तकिन्ये स्वाहा ओम ऐं ह्रीं श्रीमादित्यवर्णे तपसोदिजातो वनस्पतिस्थो वृक्षोदविल्वः तस्य फलान्तपदान्तमायान्तरायास्य श्रीं ह्रीं ऐं ओं ह्रीङ्कारबुद्धिमुक्तामणये स्वाहा ओम ऐं ह्रीं श्रीं देवसर श्रीं ह्रीं ऐं ओं ह्रीङ्कारबोधिताय स्वाहा ओम ऐं ह्रीं श्रीं श्रीं ह्रीं ऐं ओं ह्रीङ्कारमय सौवर्णस्तम्भविद्मुखाबुद्धिकाय स्वाहा ओम ऐं ह्रीं श्रीं श्रीं ह्रीं ऐं ओं ह्रीङ्कारवेदोपनिषदे स्वाहा ओम ऐं ह्रीं श्रीं मनसकामाहुतिमाजसत्यमसीमहे श्रीं ह्रीं ऐं ओं ह्रीङ्काराध्वरदक्षिणाय स्वाहा ओम ऐं ह्रीं श्रीं कर्तमेन प्रजाभूतामयि सम्भवहर्तमा श्रियं वासे मे कुले
श्रीं क्रीं ऐं ओम ह्रींगार नंदन राम नवकल्पक वल्लभ्ये स्वाहा ओम ऐं क्रीं श्रीं महासिद्धानि सिद्धिदोषमे गृहे देवी मातरस्य श्रियं भाज्य मे गृहे श्रीं क्रीं ऐं ओम ह्रींगार हिमोद्गंगाय स्वाहा ओम ऐं क्रीं श्रीं मात्रामुत्तरणे जातवेदो भावः श्रीं क्रीं ऐं ओम ह्रींगारावणभौतुभाय स्वाहा ओम ऐं क्रीं श्रीं मात्रामुत्तरणे यत्ति पिङ्गलाः पद्मालिनी चन्द्रामिलङ्गै लक्ष्मीं श्रीं क्रीं ऐं ओम ह्रींगारमन्त्रसर्वस्वाय स्वाहा ओम ऐं क्रीं श्रीं साम्मावगजातवेदो लक्ष्मीमनमहामिनीः हिरण्यप्रभूतकावो दास्योऽस्मान् विन्देयम् श्रीं क्रीं ऐं ओम ह्रींगारवरसौख्यदाय स्वाहा ओम ऐं क्रीं श्रीं शैलग्रीं सकलग्रीं स्वाहा ओम शैलग्रीं सकलग्रीं स्वाहा ओम ऐं क्रीं श्रीं महानागब्रह्मण्यम्बिकायै नमः वांग எல்லாரும் கும்பிடுறீங்க ओम ऐं क्रीं श्रीं पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतो इयं वै पूर्णाहुतिः जलममिलत् अस्यामेव प्रतिष्ठति साङ्गायी सायिकायी